श्रीजगदम्बायै नमः। एकविंशोऽध्यायः। व्यास उवाच जातकर्मादिसंस्कारान् चकार नृपतिः तदा दिने दिने जगाम आशु वृद्धिं बालकः सुलालितः नृपः संसारजं प्राप्य सुखं पुत्रसमुद्भवं ऋणत्रयविमोक्षं च मेने तेन महात्मना। षष्ठे अन्नप्राशनं तस्य कृत्वा मासि यदाविधि तृतीये अथ तथा वर्षे चूडाकरणम् उत्तमं चकार ब्राह्मणान् द्रव्यैः सम्पूज्य विविधैः धनैः गोभिश्च विविधैः दानैः याचिकान् इतरान् अपि। वर्षे च एकादशे तस्य मौञ्जीबन्धनकर्म वै कारयित्वा धनुर्वेदम् अध्यापयत पार्थिवः। अधीतवेदं पुत्रं तं राजधर्मविशारदं दृष्ट्वा तस्य अभिषेकाय मतिं चक्रे जनाधिपः। पुष्य अर्कयोगसंयुक्ते दिवसे नृप सप्तमः कारयामास संवारान् अभिषेकार्थम् आदरात् द्विजानाहूय वेदज्ञान् सर्वशास्त्रविचक्षणान् अभिषेकं चकार असौ विधिवत् स्वात्मजस्याः जलम् आनीय तीर्थेभ्यः सागरेभ्यश्च पार्थिवः स्वयं चकार विधिवत् अभिषेकं शुभे दिने धनं दत्त्वा अथ विप्रेभ्यः राज्यं पुत्रे निवेश्य सः जगाम वनमेव आशु स्वर्गकामः स भूपतिः एकवीरं नृपं कृत्वा सम्मान्य सचिवान् अथ भार्यया सह भूपालः प्रविवेश वनं वशी मैनाकशिखरे राजा कृत्वा तार्तीयम् आश्रमं नित्यं पत्रफल आहारः चिन्तयामास पार्वती। एवं स नृपतिः कृत्वा दिष्टान्ते सह भार्यया मृतः असौ वासवं लोकं गतः पुण्येन कर्मणा इन्द्रलोकं पिता प्राप्तः इति श्रुत्वा अथ हैहयः चकार वेदनिर्दिष्टं कर्म चैव ऊर्ध्वदेहिकं कृत्वा उत्तराः क्रियाः सर्वाः पितुः पार्थिवनन्दनः राज्यं चकार मेधावी पित्रा दत्तं सुसम्मतम् एकवीरः अथ धर्मज्ञः प्राप्य राज्यम् अनुत्तमं बुभुजे विविधान् भोगान् सचिवैः च सुमानितः। एकस्मिन् दिवसे राजा मन्त्रिपुत्रैः सम अन्वितः जगाम जाह्नवी तीरे हयारूढः प्रतापवान् सम्पश्यन् पादपान् रम्यान् कोकिल आलाप संयुतान् पुष्पितान् फलयुक्तान् षट्पद अली विराजितान् मुनीनामाश्रमान् दिव्यान् वेदध्वनि निनादितान् होम धूम आवृता आकाशान् मृगशाव समावृतान् केदारान् शालिसम्पक्वान् गोपिकाभिः सुरक्षितान् प्रफुल्लपङ्कज आरामान् निकुञ्जान् च मनोरमान् प्रेक्षमाणः प्रियालांस्तु चम्पकान् पनसद्रुमान् बकुलान् तिलकान् नीपान् मन्दारांश्च प्रफुल्लितान् शालान् तालान् तमालांश्च जम्बूचूत कदम्बकान् स गच्छन् जाह्नवी तोये प्रफुल्लं शतपत्रकं पङ्कजं च अतिगन्धाढ्यं पश्यद् अवनीपतिः दक्षिणे जलजस्य अथ पार्श्वे कमललोचनां कनकाभां सुकेशीं च कम्बुग्रीवां कृशोदरीं बिम्बोश्रीं सुन्दरीं किञ्चित् समुद्यत सुपयोदरां सुनासां चारु सर्वाङ्गीम् अपश्यत् कन्यकां नृपः रुदतीं तां सखीं त्यक्त्वा विह्वलां दुःखपीडितां स अश्रुनेत्रां क्रन्दमानां विजने कुररीमिव संवीक्ष्य राजा पप्रच्छ कन्यकां शोककारणं सुनसे ब्रूहि कासी त्वं कस्य पुत्री शुभानने गन्धर्वी देवकन्या अथ कथं रोदिषि सुन्दरी कथम् एकाकिनी बाले त्यक्ता केनापि कस्वरे पतितः ते क्व गतः कान्ते पिता वा ब्रूहि साम्प्रतं किं ते दुःखम् अरालब्रूः कथय अद्य ममान्तिके करोमि दुःखनाशं ते सर्वथा एव कृशोदरी न राज्ये मम तन्वङ्गी पीडां कोऽपि करोति अलं न भयं चौरजं कान्ते न राक्षसभयं तथा मयि शासति भूपाले न उत्पाताः दारुणाः भुवि भयं न व्याघ्रसिंहेभ्यः न भयं कस्यचित् भवेत् वद वामोरे कस्मात् त्वं विलापं जाह्नवी तटे करोषि त्राणहीना अत्र किं ते दुःखं वदस्व मे हन्मि अहं दुःखम् अत्युग्रं प्राणिनां पृथ्वीतले दैवं च मानुषं कान्ते व्रतम् एतत् मम अद्भुतं विशाललोचने ब्रूहि करोमि तव चिन्तितम् इत्युक्ते वचने राज्ञा श्रुत्वा उवाच मृदुस्वना शृणु राजेन्द्र वक्ष्यामि मम शोकस्य कारणं विपत्तिरहितः प्राणी कथं रुदति भूपते प्रब्रवीमि महाबाहो यदर्थं रुदति तु अहं तव राज्यात् अन्यदेशे राजा परमधार्मिकः रैभ्यः नाम महाराजः सन्तानरहितः भृशं तस्य भार्या सुविख्याता रुक्मरेखा
इति नामतः सुरूपा चतुरा साध्वी सर्वलक्षणसंयुता अपुत्रा दुःखिता कान्तम् इत्युवाच पुनः पुनः किं जीवितेन मेनाथ दिग्वृता जीवितं मम वन्द्यायाः सुखहीनायाः हि अपुत्राया धरातले इति एवं भार्यया भूपः प्रेरितः मखम् उत्तमं चकार ब्राह्मणान् तज्ञान् आहूय विधिवत्तथा पुत्रकामः धनं भूरि ददौ अथ यथा उदितं हूयमाने घृते अत्यर्थं पावकात् अतिसुप्रभात् आविर्बभूव चारु अङ्गी कन्यका शुभलक्षणा बिम्बोष्ठी सुदति शुभ्रो पूर्णचन्द्रनिभानना कनक आभा सुकेशान्ता रक्तपाडितला मृदुः सुरक्तनयना तन्वी रक्तपादतलाभृशं हुताशनात् समुद्भूता होत्रा सा स्वीकृता तदा होता प्रोवाच राजानं गृहीत्वा तां सुमध्यमां राजन् पुत्रीं गृहाण इमां सर्वलक्षणसंयुताम् एकावली इव सम्भूता हूयमानात् हुताशनात् नाम्ना च एकावली लोके ख्याता पुत्री भविष्यति सुखितः भव भूपाल पुत्र्या पुत्रसमानया सन्तोषं कुरु राजेन्द्र दत्ता देवेन विष्णुना होतुः वाक्यं नृपः श्रुत्वा दृष्ट्वा तां कन्यकां शुभां जग्राह परमप्रीतः होत्रा दत्तां सुसम्मतां गृहीत्वा नृपतिः तां तु ददौ पत्न्यै वराननाम् आभाष्य रुक्मरेखायै गृहाण सुभगे सुतां सा तां कमलपत्राक्षीं प्राप्य कन्या मनोरमां जहर्ष मुदिता राज्ञी पुत्रं प्राप्य यथा सुखं मंगलम कर्म जात कर्मादिकं शुभं पुत्र जन्म समुत्तम यत्सर्वं विधिवत् ततः समाप्य च मकं राजा द्विजेभ्यः दक्षिणां शुभां दत्त्वा विसृज्य विप्रेन्द्रान् मुदं प्राप महीपतिगे दिने दिने असितापाङ्गे पुत्रवृद्ध्या वृषं बभौ मुदं च परमां प्राप नृपभार्या सुता अन्विता उत्सवः तद्दिने तस्य प्रवृत्तः सुतजन्मजः पुत्री पुत्रसम अत्यर्थं बभूव वल्लभा किल राज्ञः मन्त्रिसुता च अहं सुबुद्धे मन्मथ आकृते यशोवती च मे नाम न समानं वय आवयोः वयस्या अहं कृता राज्ञा क्रीडनाय तया सह सदा सहचरी जाता प्रेमयुक्ता दिवानिशम् एकावली गन्धवन्ती यत्र पद्मानि पश्यति तत्र सा रमते बाला न अन्यत्र सुखमाप्नुयात् सुदूरे जाह्नवी तीरे भवन्ति कमलानि अपि रममाणा तत्र याता मत्समेता सखीयुता मया निवेदितं राजन् पुत्री ते कमल आकरान् प्रेक्षमाणा अतिदूरे सा प्रयाति निर्जने वने निषेधिता अथ पित्रा असौ गृहे कृत्वा जलाशयान् कमलान् वापयित्वा अथ पुष्पितान् भ्रमर आवृतान् तथापि निर्ययौ बाला कमलासक्ता चेतना तदा राज्ञा रक्षपालाः प्रेरिताः शस्त्रपाणयः एवं रक्षायुता तन्वी मत्समेता सखीयुता क्रीडार्थं जाह्नवी तोये नित्यम् आयाति याति च इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां षष्ठस्कन्धे राजपुत्र्या एकावल्या वर्णनं नाम एकविंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ द्वाविंशोऽध्यायः। यशोवती उवाच प्रातरुत्थाय तन्वङ्गी चलिता सा सखीयुता चामरैः विद्यमाना सा रक्षिता बहुरक्षिभिः स आयुधैश्च अतिसन्नद्धैः सहिताः वरवर्णिनी क्रीडार्थम् अत्र राजेन्द्र सम्प्राप्ता नलिनीं शुभाम् अहमपि अनया सार्धं गङ्गातीरे समागता अप्सरोभिः समेता च कमलैः क्रीडमानया एकावली तथा च अहं जाते क्रीडापरे यदा सहसा एव तदा आयातः दानवः बलसंयुतः कालकेतुः इति ख्यातः राक्षसैः बहुभिः युतः परिग असि गदा चाप बाण तोमर दृष्टा च एकावली तेन रूपयवनशालिनी द्वितीया काम्बपत्नीव क्रीडमाना सुपङ्कजैः मया उक्ते एकावली राजन् को अयं दैत्यः समागतः गच्छावः रक्षपालानां मध्ये पङ्कजलोचने विमृश्य एवं सखीं च अहं त्वरया एव गते भयात् मध्ये वै सैनिकानां तु स आयुधानां नृपात्मज कालकेतुः तु तां दृष्ट्वा मोहिनी मदनातुरः गदां गुर्वीं गृहीत्वा तु धावमानः समागतः रक्षकान् दूरतः कृत्वा जग्राह अम्बुजलोचनां त्रस्तां वेपतु संयुक्तां क्रन्दमानां कृशोदरीं त्यज एनां मां गृहाण इति मया च उक्तः अपि दानवः न मां जग्राह कामार्थः तां गृहीत्वा विनिसृतः तिष्ठ तिष्ठ इति भाषन्तः रक्षकाः तं महाबलं
प्रतिषिध्य तु सङ्ग्रामं चक्रुः विस्मयकारकं तस्यापि राक्षसाः क्रूराः सर्वतः शास्त्रपाणयः ईदुरक्षकैः सार्धं स्वामिकार्ये कृत उद्यमाः सङ्ग्रामः तु तदा जातः कालकेतोः ततारणे निहत्य रक्षकान् सर्वान् गृहीत्वा येन महाबलः युक्तः राक्षससैन्येन निर्जगाम पुरं प्रति वीक्ष्य तां रुदतीं बालां गृहीतां दानवेन तु पृष्ठतो अहं गता तत्र यत्र नीता सखी मम विक्रोशन्ति यथा सा मां पश्येत् इति पदानुगा सापि माम् आगतां वीक्ष्य किञ्चित् स्वस्था अभवत् तदा गता अहं तत्समीपे तु ताम् आभाष्य पुनः पुनः सा मां प्राप्य अतिदुःखार्ता स्तम्भस्वेदसमाकुला कण्ठे गृहीत्वा मां भूपरुरोध भृशदुःखिता सा मामाह कालकेतुः प्रीतिपूर्वम् इदं वचः समाश्वासय भीतां त्वं सखीं चञ्चललोचनां प्राप्तं मम अद्य नगरं देवलोक समं प्रिये दासो अस्मि तव रत्या हि कस्मात् क्रन्दसि कातरा कथय येनां सखीं ते अद्य स्वस्था भव सुलोचने इत्युक्त्वा मां सखी पार्श्वे सम् आरोप्य रथोत्तमे जगाम तरसा दुष्टः पुरे स्वस्य मनोहरे सैन्येन महता युक्तः प्रफुल्लवदन अम्बुजः एकावलीं तथा मां च संस्थाप्य धवले गृहे राक्षसान् ग्रहरक्षार्थं कल्पयामास कोटिशः द्वितीये दिवसे सो अथ मामुवाच रघो नृप प्रबोधय सखीं बालां शोचन्ति विरहातुरां पत्नी मे भव शुश्रोणि सुखं भुङ्क्ष्व यथा ईप्सितं राज्यं त्वदीयं चन्द्रास्ये सेवको अहं सदा तव पुनरुक्तं मया वाक्यं श्रुत्वा तद्भाषितं खरं न अहं क्षमा अप्रियं वक्तुं त्वं येनां कथय प्रभो युक्तिक्ते वचने दुष्टः मदनक्षतमानसः उवाच विनयात् येनां सखीं क्षाम उदरीं प्रियां कृशोदरी त्वया मन्त्रः निक्षिप्तः अस्ति मम उपरि तेन मे हृदयं कान्ते कृतं ते वशतां गतं तेन अहं तव दासो अद्य कृतः अस्मि इति विनिश्चयः भज मां कामबाणेन पीडितं विवशं भृशं यौवनं याति रम्भोरो चञ्चलं दुर्लभं तदा सफलं कुरु कल्याणी पतिं मां परिरभ्य च एकावली उवाच पित्रा अहं कल्पिता पूर्वं दातुं राजसुताय वै हैहयस्तु महाभागः स मया मनसा वृतः कथम् अन्यं भजे कान्तं त्यक्त्वा धर्मं सनातनं कन्याधर्मं विहाय अद्य वेत्सि शास्त्रविनिश्चयं यस्मै दद्यात् पिता कामं कन्या तं पतिम् आप्नुयात् परतन्त्रा सदा कन्या न स्वातन्त्र्यं कदाचन इत्युक्तो अपि तया पापी विरराम न मोहितः न मुमोच विशालाक्षी मां च पार्श्वस्थितां तदा पातालविवरे तस्य पुरं परमसङ्कटे राक्षसैः रक्षितं दुर्गं मण्डितं परिकावृतं तत्र तिष्ठति दुःखार्ता सखी मे प्राणवल्लभा तेन अहं विरहेण अत्र रारटीमि सुदुःखिता एकवीर उवाच कथं त्वमत्र सम्प्राप्ता पुरा तस्य दुरात्मनः विस्मयो मे महान् अत्र तत्त्वं ब्रूहि वरानने त्वया च कथितं वाक्यं सन्दिग्धं भाति भामिनी हैहयार्थे कल्पिता सा पित्रा इति मम साम्प्रतं हैहयः नाम राजा अहं न अन्यः अस्ति पृथ्वीपतिः मदर्थे कथिता सा किं सखी तव सुलोचना एतन्मे संशयं सुब्रू चेतुमर्हसि भामिनी अहं ताम् आनयिष्यामि तं हत्वा राक्षस अधमं स्थानं दर्शयमेतस्य यदि जानासि सुब्रते राज्ञे निर्वेदितं किं वा तत्पित्रे च अधिदुःखिता यस्य एषा वल्लभा पुत्री न किं जानाति तां कृतां न उद्यमः किं कृतः तेन ततो मोचनहेतवे बन्दीकृतां सुतां ज्ञात्वा कथं तिष्ठति सुस्थिरः असमर्थः नृपः किं वा कारणं ब्रूहि सत्वरं त्वया मे अपकृतं चेतः गुणान् उक्त्वा हि अमानुषान् सख्याः पङ्कजपत्राक्षी कृतः कामवशः भृशं कदा पश्यामि तां कान्तां मोचयित्वा अतिसङ्कटात् इति मे हृदयं च अद्य करोति अतिमनोरथं ब्रूहि मे गमन उपायं पुरे तस्य अतिदुर्गमे कथं त्वम् आगता तस्मात् सङ्कटात् अत्र तद्वद यशोवती उवाच बालभावात् मया मन्त्रः भगवत्या विशाम्पते प्राप्तः अस्ति ब्राह्मणात् सिद्धात् बीजध्यानपूर्वकः तत्र अवस्थितया राजन् मया चित्ते विचारितम् आराधयामि सततं चण्डिकां चण्डविक्रमां सा देवी सेविता कामं बन्धमोक्षं करिष्यति भक्त अनुकम्पिनी शक्तिः समर्था सर्वसाधने या विश्वं सृजते शक्त्या पालयति एव सा पुनः कल्पान्ते संहरति एव
निराकारा निराश्रया इति संचिन्त्य मनसा देवीं विश्वेश्वरीं शिवां ध्यात्वा रक्ताम्बरां सौम्यां सुरक्तनयनां हृदि संस्मृत्य मनसा रूपं मन्त्रजाप्य परा अभवम् उपासिता मया देवी मासम् एकं समाधिना स्वप्ने मम सम आयाता भक्तिभावेन तोषिता माम् आह अमृतया वाचा किं सुप्ता असि इति चण्डिका उत्तिष्ठया हि तरसा गङ्गातीरं मनोहरम् आगमिष्यति तत्र असौ हेकयः नृपपुङ्गवः एकवीरः महाबाहुः सर्वशत्रो विमर्दनः दत्तात्रेयेण मन्मन्त्रः महाविद्या अभिदः परः दत्तः अस्मै सोऽपि सततं माम् उपासते अतिभक्तितः मय्यासक्तमतिः नित्यं मम पूजापरायणः मामेव सर्वभूतेषु ध्यायन् आस्ते च मत्परः स ते दुःखविनाशं वै करिष्यति महामतिः मा सुतः विहरन् तत्र तव त्राता भविष्यति हत्वा तं राक्षसं घोरं मोचयिष्यति मानिनीम् एकावलीम् एकवीरः सर्वशास्त्रविशारदः पश्चात्येव पतिः कार्यः त्वया राजसुतः शुभः इत्युक्त्वा अन्तर्ददे देवी प्रबुद्धा अहं तदैव हि कथितं स्वप्नवृत्तान्तं देव्याः च आराधनं तथा प्रसन्नवदना जाता श्रुत्वा सा कमलेक्षणा विशेषेण च सन्तुष्टा मामुवाच शुचिस्मिता गच्छ तत्र त्वरायुक्ता कुरु कार्यं मम प्रिये सत्यवाक्या भगवती सा आवां मोक्षं विधास्यति इति आज्ञप्ता तया च अहं सख्या वै प्रेमयुक्तया मत्वा उपसरणं युक्तं तस्मात् स्थानात् तदा नृप चालिता अहं ततः शीघ्रं महादेवी प्रसादतः मार्गज्ञानं शीघ्रगतिः मया प्राप्ता नृपात्मज इति एतत् कथितं सर्वं कारणं मम दुःखजं कः त्वं कस्य सुतः च इति वद वीर यथा तथा इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां षष्ठस्कन्धे हैहय एकवीराय यशोवत्या एकबलिमोचनाय देवी स्वप्नवर्णनं नाम द्वाविंशोऽध्यायः सर्वं जगदम्बार्पणमस्तु। अथ त्रयोविंशोऽध्यायः व्यास उवाच तस्याः तु वचनं श्रुत्वा रमापुत्रः प्रतापवान् प्रफुल्लवदन अम्बोजः ताम् उवाच विशाम्पते राजा उवाच रम्बोरु यस्त्वया पृष्टः वृत्तान्तः विशद अक्षरः हैहयो अहं च एकवीरनाम्ना सिन्धुसुतः मनो मे यत्त्वया नूनं परतन्त्रं कृतं किल किं करोमि क्व गच्छामि विरहेण अतिपीडितः प्रथमं रूपमाख्यातं सर्वलोक अधिगं त्वया तेन मे विह्वलं जातं कामबाणहतं मनः ततः तस्याः गुणाः प्रोक्ताः तैः तु चित्तं हृतं पुनः यत्त्वया उक्तं पुनर्वाक्यं तेन मे विस्मयो अभवत् एकावल्याः वच प्रोक्तं दानव अग्रे मया वृतः हैहयः तं विना न अन्यं वृणोमि इति विनिश्चयः तेन वाक्येन तन्वङ्गी भृत्यो अहम् अधुना कृतः त्वया तस्याः शुकेशान्ते ब्रूहि किं करवाणि वां स्थानं तस्य न जानामि राक्षसस्य दुरात्मनः गतिः मे नास्ति गमने पुरे तस्मिन् सुलोचने वद मां त्वं विशालाक्षि तत्र प्रापयितुं क्षमा प्रापय आशु सखीते सा यत्र तिष्ठति सुन्दरी हत्वा तं राक्षसं क्रूरं मोचयिष्यामि साम्प्रतं विवशां शोकसन्तप्तां राजपुत्रीं तव प्रियां विमुक्तदुःखां कृत्वा आशु प्रापयिष्यामि ते पुरं पित्रे च अस्याः प्रदास्यामि कन्याम् एकवलीम् अहं पश्चाद् विवाहं कर्ता असौ राजा पुत्र्याः परन्तपः एवं ते मनसः कामः मम चापि प्रियं वदे भविष्यति स सम्पूर्णः साधनेन तव अधुना दर्शय आशु पुरं तस्य पश्य मे त्वं पराक्रमं यथा हन्मि दुराचारं परदार अपहारकं तथा कुरु प्रियं कर्तुं शक्तासि वरवर्णिनि मार्गं दर्शय तस्य अद्य पुरस्य दुर्गमस्य च असौ उवाच तन्निशम्य प्रियं वाक्यं मुदिता च पयशोवती तम् उवाच रमापुत्रं गमन उपायम् आदरात् मन्त्रं गृहाण राजेन्द्र भगवत्याः तु सिद्धिदं दर्शयिष्यामि तस्य अद्य पुरं राक्षसपालितं सज्जः भव महाभाग गमनाय मया सह सैन्येन महता युक्तः तत्र युद्धं भविष्यति कालकेतुः महावीरः राक्षसैः बलिभिः विवृतः तस्मात् मन्त्रं गृहीत्वा त्वं व्रज तत्र मया सह दर्शयिष्यामि ते मार्गं पुरस्य अस्य दुरात्मनः हत्वा तं पापकर्माणां मोचय आशु च मे सखी श्रुत्वा तद्वचनं वीरः मन्त्रं जग्राह सत्वरः दत्तात्रेयात्
देवयोगात् प्राप्तात् ज्ञानिवरात् शुभात् योगेश्वरी महामन्त्रं त्रिलोकी तिलक अभिधं तेन सर्वज्ञता जाता सर्वान्तः चारिता तथा तया सह जगाम आशु पुरं तस्यत्सु दुर्गमं रक्षितं राक्षसैः घोरैः पातालमिव पन्नगैः यशोवत्या च सैन्येन महता संयुतः नृपः तम् आयान्तं समालोक्य दूताः तस्य भयातुराः क्रोशन्तः अभिययुः पार्श्वं कालकेतोः तरस्विनः तम ऊचुः सहसा मत्वा राक्षसं काममोहितं एकावली समीपस्थं कुर्वन्तं विनयान् बहून् राजन् दूता ऊचुः राजन् यशोवती नारी कामिन्याः सहचारिणी आयाति सह सैन्येन राजपुत्रेण संयुता जयन्तः वा महाराजा कार्तिकेयः अथवा नु किम् आगच्छति बलोन्मत्तः वाहिनी सहितः किल संयतः भव राजेन्द्र संग्रामः सम् उपस्थितः देवपुत्रेण युद्धस्य त्यज वा कमलेक्षणाम् इतः दूरे अस्ति सैन्यं तद् योजनत्रयमात्रतः सज्जो भव महीपाल दुन्दुभिं घोषय आशुभै व्यासोवाच तेषां तद्वचनं श्रुत्वा राक्षसः क्रोधमूर्छितः राक्षसान् प्रेरयामास स आयुधान् स बलान् बहून् गच्छध्वं राक्षसाः सर्वे सम्मुखाः शस्त्रपाणयः तान् आज्ञाप्य कालकेतुः पप्रच प्रणयान्वितः एकावलीं समीपस्थां विवशां वृषदुःखितां को अयम् आयाति तन्वङ्गी पिता ते वा अपरः पुमान् त्वदर्थे सैन्यसंयुक्तः ब्रूहि सत्यं कृशोदरी पिता ते यदि सम्प्राप्तः नेतुं त्वां विरहातुरः ज्ञात्वा ते पितरं सम्यक् सङ्ग्रामं न करोमि अहम् आनयित्वा गृहे पूजां रत्नैः वस्त्रैः हयैः शुभैः करोमि तस्य च आतिथ्यं गृहे प्राप्तस्य सर्वथा अन्यश्चेत् यदि सम्प्राप्तः तं हन्मे निशितैः शरैः आनीतः किल कालेन मरणाय महात्मना तस्माद् वद विशालाक्षि को अयम् आयाति मन्ददीः अज्ञात्वा मां दुरादर्शं कालरूपं महाबलम् एकावली उवाच न जाने अहं महाभाग को अयम् आयाति सत्वरः न मे अस्ति विदितः कोऽपि स्थितायाः तव बन्धने न अयं पिता मे न भ्राता कोऽपि अन्यः अस्ति महाबलः किमर्थमिह च आयाति न अहं वेद विनिश्चयं दैत्य उवाच एवं वदन्ति अमी दूताः वयस्या ते यशोवती सम् आनीय च तं वीरम् आगता इति कृत उद्यमा क्व गता सा सखी कान्ते विदग्धा कार्यनिश्चये न अन्यः कोऽपि मम अरातिः यो मे प्रतिबलो भवेत् व्यास उवाच एतस्मिन् अन्तरे दूताः तत्र अन्ये वै समागताः तेह ऊचतुः त्वरिताः भीताः कालकेतुं गृहे स्थितं किं स्वस्थः असि महाराज समीपे सैन्यमागतं निर्गच्छ नगरातोर्णं सैन्येन महतावृतः इति तेषां वच श्रुत्वा कालकेतुः महाबलः रथमारुह्य त्वरितः निर्ययौ स्वपुरात् बहिः एकवीरो अपि सहसा हयारूढः प्रतापवान् आगतः तत्र कामिन्या विरहेण समाकुलः युद्धं तयोः अभूत् तत्र वृत्र वासव्योः इव शस्त्र अस्त्रैः बहुधा मुक्तैः आदीपित दिगन्तरं वर्तमाने तदा युद्धे कातराणां भयावहै गदया ताडयामास दैत्यं सिन्धुसुतासुतः स गत असुः पपात उर्व्यां वज्र आहतैव अचलः पलायित्वा गताः सर्वे राक्षसाः भयपीडिताः यशोवती ततो गत्वा वेगात् एकावलीं तदा उवाच मधुरां वाणीं विस्मितां मुदिताभृशं ये हि आळी नृपपुत्रेण दानवो असौ निपातितः एकवीरेण धीरेण युद्धं कृत्वा सुदारुणं स्कन्दावारे अपि असौ राजा तिष्ठति अद्य श्रमातुरः दर्शनं काङ्क्षमाणः ते श्रुत रूपगुणः तव पश्य तं कुटिल अपाङ्गी मनोभव समं नृपं कथिता त्वं मया पूर्वं तस्य अग्रे जाह्नवीतटे पूर्ण अनुरागः सञ्जातः तेन असौ विरहातुरः वाञ्छति त्वां चारुरूपां द्रष्टुं नृपतिनन्दनः सा तस्या वचनं श्रुत्वा गमनाय मनोददे लज्जमाना भृशं भीत्या कौमारं प्राप्तया तया कथं तस्य मुखं द्रक्ष्ये कुमारी हि अवशाभृशं स मां गृह्णाति कामार्थः इति चिन्ताकुला सति यशोवत्या युता तत्र नरयान स्थिता ययौ स्कन्दावारे मलिन अम्बरधारिणी तम् आगतां विशालाक्षीं दृष्ट्वा राजसुतः अब्रवीत् दर्शनं देहि तन्वङ्गी त्रिषितो नयने मम कामातुरं च तं वीक्ष्य तां च लज्जाबरावृतां
नीतिज्ञा शिष्टमार्गज्ञा तम् उवाच यशोवती राजपुत्र पितापि अस्याः त्वां येनं दातुमिच्छति येषापि त्वद्वशा नूनं भविता सङ्गमः तव कालं प्रतीक्ष्य राजेन्द्र नय येनां पितुरन्तिकं स विवाहविधिं कृत्वा दास्यति इति विनिश्चयः स तस्याः वचनं तथ्यं मत्वा सैन्यसमन्वितः समेतः कामिनीभ्यां तु ययौ तत्पितुः आश्रमं राजपुत्रीं तथा आयातां श्रुत्वा प्रेमसमन्वितः प्रायेव सम्मुखः तूर्णं सचिवैः परिवेष्टितः बहुभिः दिवसैः दृष्टा पुत्री सा मलिन अम्बर यशोवत्या तु वृत्तान्तः कथितः विस्तरात् पुनः एकवीरं मिलित्वा असौ गृहम् आनीय च आदरात् पुण्ये अङ्गीकारयामास विवाहं विधिपूर्वकं पारिबर्हं ततो दत्त्वा सम्पूज्य विधिवत्तथा पुत्रीं विसर्जयामास यशोवत्या समन्विताम् एवं विवाहे संवृते रमापुत्रः मुदान्वितः गृहं प्राप्य बहून् भोगान् बुभुजे प्रियया समं बभूव तस्यां पुत्रः तु कृतवीर्य अभिदः किल तत्सुतः कार्तवीर्यः तो वंशो अयं कथितः मया इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रसंहितायां षष्ठस्कन्धे एकवीर एकावल्योः विवाहवर्णनं नाम त्रयोविंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ चतुर्विंशोऽध्यायः। राजोवाच भगवन्स्त्वन्मुखाम्बोजात् क्षुतं दिव्यकथारसं न तृप्तिम् अधिगच्छामि पिबंस्तु सुदया समं विचित्रम् इदम् आख्यानं कथितं भवता मम कैकयानां समुत्पत्तिः विस्तरात् विस्मयप्रदा परं कौतूहलं मे अत्र यद्विष्णुः कमलापतिः देवदेवः जगन्नाथः सृष्टिस्थितिः अन्तकारकः सोऽपि अश्वभावमापन्नः भगवान् हरिः अच्युतः परतन्त्रः कथं जातः स्वतन्त्रः पुरुषोत्तमः एतन्मे संशयं ब्रह्मन् चेतुमर्हसि साम्प्रतं सर्वज्ञस्त्वं मुनिश्रेष्ठ ब्रूहि वृत्तान्तम् अद्भुतं। व्यासोवाच शृणु राजन् प्रवक्ष्यामि सन्देहस्य अस्य निर्णयं यथा श्रुतं मया पूर्वं नारदात् मुनिसत्तमात् ब्रह्मणः मानसः पुत्रः नारदः नाम तापसः सर्वज्ञः सर्वगतः शान्तः सर्वलोकप्रियः कविः स च एकदा मुनिश्रेष्ठः विचरन् पृथ्वीमिमां बाधयन् महतीं वीणां स्वरतान समन्वितां बृहद्रतन्तर आदीनां साम्नां वेदान् अनेकशः गायन् गायत्रम् अमृतं सम्प्राप्तः अथ मम आश्रमं शम्याप्रासं महातीर्थं सरस्वत्याः सुपावनं निवासं मुनिमुख्यानां शर्मदं ज्ञानदं तदा तम् आगतम् अहं प्रेक्ष्य बहु ब्रह्मपुत्रं महादितिम् अभ्युत्थानादिकं सर्वं कृतवान् अर्चनादिकम् अर्घ्यपाद्य विधिं कृत्वा तस्य आसन स्थितस्य च उपविष्टः समीपे अहं मुनेः अमिततेजसः दृष्ट्वा विश्रामिणं श्रान्तं नारदं ज्ञानपारदं तम् अपृच्छम् अहं राजन् यत्पृष्टो अहं त्वया अधुना असारे अस्मिन्स्तु संसारे प्राणिना किं सुखं मुने न पश्यामि विनिश्चित्य कदाचित् कुत्रचित् क्वचित् द्वीपे जातः जनन्या अहं सम्यक् सन्त्यक्तः तत्क्षणादपि अनाश्रयः वने वृद्धिं प्राप्तः कर्म अनुसारतः तपः तप्तं मया च उग्रं पर्वते बहुवार्षिकं पुत्रकामेन देवर्षे शङ्करः समुपासितः ततो मया शुकः प्राप्तः पुत्रः ज्ञानवताम्बरः पाठितस्तु मया सम्यक् वेदानां सार आदितः स त्यक्त्वा मां गतः क्वा अपि रुदन्तं विरहातुरं लोकात् लोकान्तरं साधो वचनात् तव बोधितः ततो अहं पुत्रसन्तप्तः त्यक्त्वा मेरुं महागिरिं मातरं मनसा कृत्वा सम्प्राप्तः कुरु जाङ्गलं पुत्रस्नेहात् अतितरां कृश अङ्गः शोकसंयुतः जानन् मिथ्या इति संसारं मायापाश नियन्त्रितः ततो राज्ञा वृतां ज्ञात्वा मातरं वासवीं शुभां स्थितः अत्रैव आश्रमं कृत्वा सरस्वत्याः तटे शुभे शन्तनुः स्वर्गतिं प्राप्तः विदुरा जननी स्थिता पुत्रद्वययुता साध्वी भीष्मेण प्रतिपालिता चित्रांगदः कृतः राजा गंगापुत्रेण धीमता कालेन सह अपि मे भ्राता मृतः कामसमद्युतिः ततः सत्यवती माता निमग्ना शोकसागरे चित्रांगदं मृतं पुत्रं रुरोध वृषमातुरा सम्प्राप्तः अहं महाभाग ज्ञात्वा तां दुःखितां सतीम् आश्वासिता मया अत्यर्थं भीष्मेण च महात्मना विचित्रवीर्यः तु अपरः वीर्यवान् पृथ्वीपतिः कृतः भीष्मेण भ्राता वै स्त्रीराज्य विमुखेन च
काशीराजसुते रम्ये विजित्य पृथ्वीपतीन् भीष्मेन आनीय स्वबलात् कन्यके द्वे समर्पिते सत्यवते शुभे काले विवाहः परिकल्पितः भ्रातुः विचित्रवीर्यस्य तदा अहं सुखितः अभवं पुनः सः अपि मृतः भ्राता यक्ष्मणा पीडितः वृषम् अनपत्यः युवा धन्वी माता मे दुःखिता अभवत् काशीराजसुते द्वे तु मृतं दृष्ट्वा पतिं तदा पतिव्रताः धर्मपरे भगिन्यौ सम्बभूवतुः ते ऊचतुः सतीं श्वश्रूं रुदतीं वृषदुःखितां पतिना सह गामिन्यौ भविष्यावः हुताशने पुत्रेण सह ते श्वश्रू स्वर्गे गत्वा अथ नन्दने सुखेन विहरिष्यावः पतिना सह संयुते निवारिते तदा मात्रा वध्वौ तस्मात् महा उद्यमात् स्नेहभावं समाश्रित्य भीष्मस्य वचनात् तदा गाङ्गेयेन च मात्रा मे सम्मन्त्रय च परस्परं कृत्वा ऊर्ध्वदेहिकं सर्वं संस्मृतः अहं गजाह्वये स्मृतमात्रस्थो मात्रा वै ज्ञात्वा भावमनोगतं तरसा एव आगतः च अहं नगरं नागसाह्वयं प्रणम्य मातरं मूर्ध्ना संस्थितः अथ कृताञ्जलिः ताम् अब्रवं सुतप्त अङ्गीं पुत्रशोकेन कर्षिता मातः त्वया किम् आहूतः मनसा अहं तपस्विनः आज्ञापय महत्कार्ये दासो अस्मि करवाणि किं त्वं मे तीर्थं परं मातः देवश्च प्रतितः परः आगतः चिन्तितश्च अत्र ब्रूहि कृत्यं तव प्रियं व्यास उवाच इत्युक्त्वा अहं स्थितः तत्र मातुः अग्रे यदा मुने तदा सा माम् उवाच इदं पश्यन्ति भीष्ममन्तिके पुत्र ते अद्य मृतः भ्राता पीडितः राजयक्ष्मणा तेन अहं दुःखिता जाता वंशच्छेदभयात् इह तस्मात् त्वम् अद्य मेधाविन् मया आहूतः समाधिना गाङ्गेयस्य मतेन अत्र पाराशर्य अर्थसिद्धये कुलं स्थापय नष्टं त्वं शन्तनोः नामकारणात् रक्ष मां दुःखतः कृष्ण वंशच्छेदः उद्भवात् द्रुतं काशीराजसुते भार्ये भ्रातुः तव यवियसः साधोः विचित्रवीर्यस्य रूपयवनभूषिते ताभ्यां संगम्य मेधाविन् पुत्र उत्पादनकं कुरु रक्षस्व भारतं वंशं न अत्र दोषो अस्ति कर्हिचित् व्यासोवाच इति मातर्वचः श्रुत्वा जातः चिन्तातुरः हि अहं लज्जया आकुलचित्तः ताम् अब्रवं विनयानतः मातः पाप अधिकं कर्म परदार अभिमर्शनं ज्ञात्वा धर्मपथं सम्यक् करोमि कथम् आदरात् तथा यवियसः भ्रातुः वधूः कन्या प्रकीर्तिता व्यभिचारं कथं कुर्याम् अधीत्य निगमान् अहम् अन्यायेन न कर्तव्यं सर्वथा कुलरक्षणं न तरन्ति हि संसारात् पितरः पापकारिणः लोकानाम् उपदेष्टा यः पुराणानां प्रवर्तकः स कथं कुत्सितं कर्म ज्ञात्वा कुर्यात् महा अद्भुतम् पुनरुक्तः हि अहं मात्रा रुदत्या वृषम् अन्तिके पुत्रशोक अतितप्ता या वंशरक्षणकाम्यया पाराशर्य न ते दोषः वचनात् मम पुत्रक गुरूणां वचनं तथ्यं स दोषम् अपि मानवैः कर्तव्यम् अविचार्य एव शिष्टाचार प्रमाणतः वचनं कुरु मे पुत्र न ते दोषा अस्ति मानद पुत्रस्य जननं कृत्वा सुखिनीं कुरु मातरं विशेषेण तु सन्तप्तां मग्नां शोकार्णवे सुत इति तां ब्रुवन्तीं श्रुत्वा तदा सुरनदीसुतः माम् उवाच विशेषज्ञः सूक्ष्मधर्मस्य निर्णये द्वैपायन विचारो अत्र न कर्तव्यः त्वया अनग मातुः वचनम् आदाय विहरस्व यथा सुखं व्यासोवाच इति तस्य वच श्रुत्वा मातुश्च प्रार्थनं तथा निश्शङ्कः अहं तदा जातः कार्ये तस्मिन् जुगुप्सिते अम्बिकायां प्रवृत्तः अहं ऋतुमत्यां मुदा निशि मयि विमनसायां तु तापसे कुत्सिते भृशं शप्ता मया सा शुश्रेणी प्रसङ्गे प्रथमे तदा अन्धः ते भविता पुत्रः यतः नेत्रे निमीलिते द्वितीये अन्हि मुनिश्रेष्ठ पृष्ठः मात्रा रखः पुनः भविष्यति सुतः पुत्र काशीराजसुता उदरे मया उक्ता जननी तत्र व्रीडानम्रमुखेन विनेत्रः भविता पुत्रः मातः शापात् मम एव हि तया निर्भर्त्सितः तत्र कठोरवचसा मुने कथं पुत्र त्वया शप्ता पुत्रः ते अन्धो भविष्यति इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रायां संहितायां षष्ठस्कन्धे अम्बिकायां नियोगात् पुत्र उत्पादनाय धारणवर्णनं नाम चतुर्विंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु।
अथ पञ्चविंशोऽध्यायः। व्यास उवाच वासवी चकिता जाता श्रुत्वा मे वाक्यमीदृशं दाशेयी मामुवाच इदं पुत्रार्थे वृषमातुरा अम्बालिका वधूः धन्या काशीराजसुता सुता भार्या विचित्रवीर्यस्य विधवा शोकसंयुता सर्वलक्षणसम्पन्ना रूपयौवनशालिनी तस्यां जनय सङ्गं त्वं कृत्वा पुत्रं सुसम्मतं न अन्धः राजा अधिकारी स्यात् तस्मात् पुत्रं मनोहरम् उत्पादय राजपुत्र्यां वचनात् मम मानद इत्युक्तो अहं तदा मात्रा स्थितः तत्र गजाह्वये यावद् ऋतुमती जाता काशीराजसुधामुने एकान्ते शयनागारे प्राप्ता सा मम सन्निधौ लज्जमाना सुखेशान्ता स्वश्रुवचनात् तदा दृष्ट्वा मां जटिलं दान्तं तापसं रसवर्जितं सा स्वेदवदना जाता पाण्डुरा विमना भृशं कुपितो अहं तदा दृष्ट्वा कामिनीं निशि सङ्गतां वेपमानां स्थितां पार्श्वे हि अब्रवं तामहं मृषा दृष्ट्वा मां यदि गर्वेण पाण्डुवर्णा समावृता अतस्ते तनयः पाण्डुः भविष्यति सुमध्यमे इत्युक्त्वा निशि तत्र एव स्थितः अम्बालिकया युतः भुक्त्वा तां निशि निर्यातः स्थानम् आपृच्छ्य मातरम् ततस्ताभ्यां सुतौ काले प्रसूतौ अन्धपाण्डुरौ धृतराष्ट्रश्च पाण्डुश्च प्रतितौ सम्बभूवतुः मातामेव न जाता तादृशौ वीक्ष्य तौ सुतौ ततः संवत्सरस्य अन्ते मामाहूय तदा अब्रवीत् द्वैपायन सुतौ जातौ राज्ययोग्यौ न तादृशौ अन्यं मनोहरं पुत्रं समुत्पादय मे प्रियं तथा इति सा मया प्रोक्ता मुदिता जननी तदा अम्बिकायां प्रार्थयामास सुतार्धे कालागते पुत्री व्यासं समालिङ्ग्य पुत्रमुत्पादय अद्भुतं कुरु वंशस्य कर्तारं राज्ययोगं वरानने वधूः लज्जान्विता किञ्चित् न उवाच वचनं तदा गतो अहं शयन आगारे मातुः तद्वचनात् निशि दासी विचित्रवीर्यस्य रूपयौवनसंयुता प्रेषिता अम्बिकया तु अत्र विचित्र आभरण अम्बरा चन्दन आरक्तदेहा सा पुष्पमाला विभूषिता आयाता हाव संयुक्ता सुकेशी हंसगामिनी पर्यङ्के मां समावेश्य संस्थिता प्रेम संयुता प्रसन्नो अहं तदा तस्या विलासेन अभवं मुने रात्रौ संक्रीडितं प्रेम्णा तया सह मया वृषं वरो दत्तः पुनः तस्य प्रसन्नेन तु नारद सुभगे भविता पुत्रः सर्वलक्षणसंयुतः सुरूपः सर्वधर्मज्ञः सत्यवादी शमेरतः स तदा विदुरः जातः त्रयः पुत्राः मया अभवन् माया वृद्धिं गता साधो परक्षेत्र उद्भवे मम विस्मृतः शुकसम्बन्धी विरहः शोककारणं दृष्ट्वा त्रीन् स्वसुतान् कामं बलिनः वीर्यसम्मतान् माया बलवती ब्रह्मन् दुस्त्यजा हि अकृतात्मभिः अरूपा च निरालम्बा ज्ञानिनामपि मोहिनी मातरी स्नेहसम्बद्धं तथा पुत्रेषु संवृतं न मे चित्तं वने शान्तिम् अगात् मुनिवरोत्तम दोल आरूढं मनः जातं कदाचित् हस्तिनापुरे पुनः सरस्वती तीरे न च एकत्र व्यवस्थितिः कदाचित् चिन्तयन् ज्ञानं मानसे प्रतिभाति वै के अमी पुत्राः क्व मोहो अयं न श्राद्धार्हः मृतस्य मे न श्राद्धार्हाः मृतस्य मे व्यभिचार उद्भवाः किं मे सुखदाः स्युः सुताः किल माया बलवती मोहं वितनोति हि मानसे जानन् मोह अन्धकूपे अस्मिन् पतितो अहं मृषामुने इति अकुर्वं रघः तापं कदाचित् सुसमाहितः राज्यं प्रापः तथा पाण्डुः बलवान् भीष्म सम्मतः तदा मम मनोजातं प्रसन्नं सुता कारणात् कुन्ती माद्री सुरूपे द्वे भार्ये तस्य बभूवतुः शूरसेन सुता कुन्ती मद्रराजसुता अपरा स शापं द्विजतः प्राप्य कामिनी द्वय संयुतः पाण्डुः निर्वेदमापन्नः त्यक्त्वा राज्यं वनं गतः तदा माम् आविशत् शोकः श्रुत्वा पुत्रं वने स्थितं गतो अहं तत्र यत्र असौ भार्याभ्यां सह संस्थितः तम् आश्वास्य वने पाण्डुं पुनः प्राप्तः गजाह्वये धृतराष्ट्रं समाभाष्य हि अगमं ब्रह्मजातटे क्षेत्रजान् पञ्चपुत्रान् सह समुत्पाद्य वनाश्रमे धर्मतः वायुतः शक्रात् अश्विभ्यां पञ्चपाण्डवान् युधिष्ठिरः भीमसेनः तथैव अर्जुनः इत्यपि कुन्तीपुत्राः सम् आख्याताः धर्म अनिल सुरेश जाः नकुलः सह देवश्च मद्रराजसुता
सुतौ कदाचित् तु रहो माद्रीं समालिङ्ग्य महीपतिः मृतः शापातु मुनिभिः संस्कृतः हुतबुक्मुखे माद्री तत्र सती भूत्वा प्रविष्टा पतिना सह स्थिता पुत्रयुता कुन्ती ज्वलिते जातवेदसी मुनेः सुतसंयुक्तां शूरसेन सुतां तदा दुःखितां पतिहीनां ताम् आनिन्युः गजाह्वये समर्पिता अथ भीष्माय विदुराय महात्मने श्रुत्वा अहं सुखदुःखाभ्यां पीडितस्तु परात्मभिः भीष्मेण पालिताः पुत्राः पाण्डोः इति विचिन्त्यते विदुरेण तथा प्रीत्या धृतराष्ट्रेण धीमता दुर्योधनादयः तस्य पुत्राः ये क्रूरमानसाः एकत्र स्थितिमापन्नाः विरोधं चक्रुः अद्भुतं द्रोणाचार्यः तु सम्प्राप्तः तत्र भीष्मेण मानितः अध्यापनाय पुत्राणां पुरे तस्मिन् निवासिनः कर्णः कुन्त्याः परित्यक्तः जातमात्रः शिशुः यदा सूतेन पालितः नद्यां प्राप्तश्च अधिरतेन दुर्योधनप्रियश्च अभूत् कर्णः शूरतमः तथा परस्परं विरोधो अभूत् भीम दुर्योधनादिषु धृतराष्ट्रस्तु सञ्चिन्त्य क्लेशं पुत्रेषु तेषु च निवासं कल्पयामास पाण्डवानां महात्मना विरोधशमनाय एव नगरे वारणावते दुर्योधनेन तत्र एव द्रोहात् जतुगृहाणि वै कारितानि च दिव्यानि प्रेष्य मित्रं पुरोचनं श्रुत्वा जतुग्रहे दग्धान् पाण्डवान् पृथयायुतान् पौत्रभावात् मुनिश्रेष्ठ मग्नो अहं व्यसनार्णवे शोकातुरः भृशं शून्ये वने पश्यन् अहर्निशं दृष्टा मया एकचक्रायां पाण्डवाः दुःखकर्षिताः ततः तुष्टमनाः च अहं जातः पार्थान् विलोक्य च प्रेरिताः ते मया तूर्णं द्रुपदस्य पुरं प्रति ते गताः तत्र दुःखार्ताः विप्रवेशधराः कृशाः मृगचर्मपरिधानाः सभायां संस्थिताः तदा कृत्वा पराक्रमं जिष्णुः स जित्वा द्रुपदात्मजा चक्रुः विवाहं मानिन्याः पञ्च एव मातृवाक्यतः दृष्ट्वा विवाहं तेषां तो मुदितो अहं भृशं ततो नागाह्वये प्राप्ताः पाञ्चाली सहिताः मुने निवासं काण्डवप्रस्थं धृतराष्ट्रेण कल्पितं पाण्डवानां द्विजश्रेष्ठ वसुदेवसुतेन वै तर्पितः पावकः तत्र विष्णुना सह जिष्णुना राजसूयः कृतः यज्ञः तदा अहं मुदितो अभवं दृष्ट्वा अथ विभवं तेषां तथा मयकृतां सभां दुर्योधनः अतिसन्तप्तः दुरोधरम् अथ अकरोत् दुर्द्यूतवेदी शकुनिः अनक्षज्ञश्च धर्मजः हृतं राज्यं धनं सर्वं याज्ञसेनी च क्लेशिता वने 12 वर्षाणि पाण्डवाः ते विवासिताः पाञ्चाली सहिताः तेन दुःखं मे जनितं भृशम् एवं नारद संसारे सुख दुःखात्मके भृशं निमग्नो अहं भ्रमेण एव जानन् धर्मं सनातनं को अहं कस्य सुताः ते अमी का माता किं सुखं पुनः येन मे हृदयं मोहात् भ्रमति इति दिवानिशं किं करोमि क्व गच्छामि सन्तोषः न अधिगच्छति दोलारूढं मनो मे अत्र चञ्चलं न स्थिरं भवेत् सर्वज्ञोऽसि मुनिश्रेष्ठ सन्देहं मे निवर्तय तथा कुरु यथा अहं स्यां सुखितः विगतज्वरः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां षष्ठस्कन्धे व्यास स्वकीय मोहवर्णनं नाम पञ्चविंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ षड्विंशोऽध्यायः। व्यास उवाच इति मे वचनं श्रुत्वा नारदः परमार्थवित् मामाह च स्मितं कृत्वा पृच्छन्तं मोहकारणं। नारद उवाच पाराशर्य पुराणज्ञः किं पृच्छसि सुनिश्चयं संसारे अस्मिन् विना मोहं कोऽपि नास्ति शरीरवान्। ब्रह्मा विष्णुः तथा रुद्रः सनकः कपिलः तथा मायया वेष्टिताः सर्वे भ्रमन्ति भववर्तमनि। ज्ञानिनं मां जनः वेति भ्रान्तो अहं सर्वलोकवित्। शृणु मे पूर्ववृत्तान्तं प्रब्रवीमि। सुनिश्चितं दुःखं मया यथा पूर्वम् अनुभूतं महत्तरं। स्वकृतेन च मोहेन भार्यार्थे वासवीसुत। एकदा पर्वतश्च अहं देवलोकात् महीतलं
प्राप्तः विलोकनार्थाय भारतं खण्डमुत्तमं भ्रमन्तौ सहितौ उर्व्यां पश्यन्तौ तीर्थमण्डलं पावनानि च स्थानानि मुनीनाम् आश्रमान् शुभान् शपथं देवलोकात् कृत्वा पूर्वं परस्परं चलितौ समयं च इमं सम्मन्त्रया निश्चयेन वै चित्तवृत्तिस्तु वक्तव्या यादृशी यस्य जायते शुभा वापि अशुभा वापि न गोप्तव्या कदाचन भोजन इच्छा धन इच्छापि रति इच्छा वा भवेत् अपि यादृशी यस्य चित्ते तु कथनीया परस्परम् इति आवां समयं कृत्वा स्वर्गात् भूलोकम् आगतौ एकचित्तौ मुनिभूतौ विचरन्तौ यथा इच्छया एवं भ्रमन्तौ लोके अस्मिन् ग्रीष्मान्ते समुपागते सञ्जयस्य पुरं रम्यं सम्प्राप्तौ नृपतेः पुनः तेन सम्पूजितौ भक्त्या राज्ञा सम्मानितौ भृशं स्थितौ तत्र गृहे तस्य चातुर्मास्य महात्मनः वार्षिकाः चतुरः मासाः दुर्गमाः पति सर्वदा तस्माद् एकत्र विबुधैः स्थातव्यम् इति निश्चयः 8 मासांस्तु प्रवसेत् सदा कार्यवशात् द्विजः वर्षाकाले न गन्तव्यं प्रवासे सुखमिच्छता इति संचिन्त्य मनसा सञ्जयस्य गृहे गता तदा संस्थितौ मानितौ राज्ञा कृत आतिथ्यौ महात्मना दमयन्ती इति विख्याता तस्य पुत्री महीपतेः आज्ञप्ता परिचर्यार्थं सुदती सुन्दरी वृषं विवेकज्ञा विशालाक्षी राजपुत्री कृत उद्यमा सेवनं सर्वकाले च व्यददात् उभयोः अपि स्नानार्थम् उदकं काले भोजनं मृष्टम् आयतं मुखवासं तथा च अन्यं यदिष्टं तदा ददाति सा मनः अभिलषतान् कामान् उभयोः अपि कन्यका व्यजन आसन शय्यादीन् वाञ्छितान् अपि अकल्पयत् एवं संसेव्यमानौ तु स्थितौ राज्ञः गृहे किल वेद अध्ययन संशीलौ आवां वेदव्रते रतौ अहं वीणां करे कृत्वा साधयित्वा स्वरोत्तमं गायत्रं नाम सुस्वादम् अगां कर्णरसायनम् राजपुत्री तु तच्छ्रुत्वा सामगानं मनोहरं बभूव मयि रागाढ्या प्रीतियुक्ता विशारदा दिने दिने अनुरागः अस्याः मयि वृद्धिं गतः परः ममापि प्रीतियुक्तायां मनः जातं स्पृहा परं मम तस्य च सा कन्या भोजनादिषु कर्हिचित् अकरोद अन्तरं किञ्चित् सेवाभेदं रसान्विता स्नानाय उष्णजलं मह्यं पर्वताय च शीतलं दधि मह्यं तदा तक्रं पर्वताय अकल्पयत् शयनाः आस्तरणं शुभ्रं शयन आस्तरणं शुभ्रं मदर्थे पर्यकल्पयत् प्रीत्या परमया यद्वत् पर्वताय न तादृशं विलोकयति मां प्रेम्णा सुन्दरी न च पर्वतं ततो अस्याः तादृशं दृष्ट्वा पर्वतः प्रेमकारणं मनसा चिन्तयामास किम् एतत् इति विस्मितः पप्रच्छ मां रहः सम्यक् ब्रूहि नारद सर्वथा राजपुत्री त्वयि प्रेम करोति मुदिता भृशं ददाति भक्ष्यभोज्यानि स्नेहयुक्ता समन्ततः न तथा मयि भेदः अत्र सन्देहं जनयति असौ मन्यते त्वां पतिं कर्तुं सर्वथा संजय आत्मजा तवापि तादृशं भावं जानामि लक्षणैः अहं नेत्र वक्त्र विकारैश्च ज्ञायते प्रीतिकारणं सत्यं वद न ते मिथ्या वक्तव्यं वचनं मुने स्वर्गतः समयं कृत्वा चलितौ संस्मर अधुना नारद उवाच पृष्टो अहं पर्वतेन इदं कारणं तु हठात् यदा तदा अहं सम आक्रान्तः सञ्जातश्च अब्रुवं पुनः पर्वत एषा विशालाक्षीं पतिं मां कर्तुम् उद्यता ममापि मानसः भावः वर्तते अस्यां विशेषतः तत् श्रुत्वा वचनं सत्यं पर्वतः कोपसंयुतः माम् उवाच मुनिः वाक्यं दिग् इति पुनः प्रथमं शपथान् कृत्वा वञ्चितो अहं त्वया यतः भव वानरवक्त्रः त्वं शापात् च मम पितृदुःख इति शब्दः तु तेन अहं कुपितेन महात्मना सहसा हि अभवं क्रूरः शाकामृगमुखः तदा मयापि न कृता तस्मिन् क्षमा तु भगिनीसुते सोऽपि शप्तः अतिकोपाद्वै मा स्वर्गे ते गतिः किल स्वल्पे अपराधे यस्मात् मां शप्तवान् असि पर्वत तस्मात् तव अपि मन्दात्मन् मृत्युलोके स्थितिः किल पर्वतस्थो गतः तस्मात् नगरात् विमनाभृशम् अहं वानरवक्त्रस्तु सञ्जातः तत्क्षणात् अपि दृष्ट्वा मां वानरं क्रूरं राजपुत्री विलक्षणा विमना अतीव सञ्जाता वीणाश्रवणलालसा
व्यासोवाच ततः किम् अभवत् ब्रह्मन् कथं शापात् निवर्तितः मानुष आस्यः पुनर्जातः भवान् ब्रूहि यथाविधि पर्वतः क्व गतः भूयः सङ्गमः युवयोः अभूत् कदा कुत्र कथं सर्वं विस्तरेण वदस्वः नारद उवाच किं ब्रवीमि महाभाग माययाः चरितं महत् दुःखितो अहं वृषं तत्र पर्वते ऋषिते गते पुनः सेवापरा अत्यर्थं राजपुत्री मम अभवत् गते अतः पर्वते कामं स्थितः तत्रैव सद्मनि अहं दुःख अन्वितः दीनः तथा वानरवत् मुखः विशेषेण तु चिन्तार्थः किं मे स्यादिति चिन्तयन् सञ्जयः अतः सुतां दृष्ट्वा किञ्चित् प्रकटयौवनां विवाहार्थे राजसुधाम् अपृच्छत् सचिवं तदा विवाहकालः सम्प्राप्तः सुतायाः मम साम्प्रतं योग्यं वरं मम ब्रूहि राजपुत्रं सुसम्मतं रूप औदार्य गुणैः युक्तं शूरं सकुलसम्भवम् विवाहं विधिवत् पुत्र्याः करोमि किल साम्प्रतं प्रधानस्तु अब्रवीत् राजन् राजपुत्रा हि अनेकशः वर्तन्ते भुवि पुत्र्याः ते योग्याः सर्वगुणान्विताः यस्मिन् रुचिः ते राजेन्द्र तम् आहूय नृपात्मजं देहि कन्यां धनं भूरि हस्ति अश्वरथ संयुतं नारद उवाच पितुः चिकीर्षितं ज्ञात्वा दमयन्ति तदा नृपं दात्र्या मुखेन वाक्यज्ञा तम् उवाच रखः स्थितं दात्री उवाच दमयन्ति महाराज पुत्री ते माम् अत अब्रवीत् पितरं ब्रूहि दात्रेयी वचनात् मे सुखान्वितं मया वृतः अत मेधावी नारदः महतीयुतः नादमोहितया कामं न अन्यः कोऽपि प्रियो मम कुरु मे वाञ्छितं तात विवाहं मुनिना सह न अन्यं वरिष्ये धर्मज्ञ नारदं तु पतिं विना मग्ना अहं नादसिन्धौ वै नक्रहीने रसात्मके अक्षरे सुखसम्पूर्णं तिमिङ्गिलविवर्जिते इति श्रीदेवी भागवते महापुराणे अष्टादशसहस्रां संहितायां षष्ठस्कन्धे दमयन्ती विवाहप्रस्ताववर्णनं नाम षड्विंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ सप्तविंशोऽध्यायः। नारद उवाच तत्पुत्र्या वचनं श्रुत्वा राजा दात्रीमुखात् ततः भार्यां प्रोवाच कैकेयीं समीपस्थां सुलोचनां राज उवाच यदुक्तं वचनं कान्ते दात्र्या तत्तु त्वया श्रुतं वृतो अयं नारदः कामन् मुनिः वानरवक्त्रभाक् किमिदं चिन्तितं पुत्र्या बुद्धिहीनं विचेष्टितं कथम् अस्मै मया देया कन्या हरिमुखाय सा क्व असौ बिच्छु कुरूपः क्व दमयन्ति मम आत्मजा विपरीतम् इदं कार्यं न विधेयं कदाचन ताम् एकान्तेषु केशान्ते निवारय हठात्सुतां युक्त्या मुनिरतां मुग्धां शास्त्रवृद्ध अनुसारया इति भर्तृवचः श्रुत्वा जननी ताम् अथ अब्रवीत् क्व ते रूपं मुनिः क्व असौ वानर आस्यः अदनः पुनः कथं मोहम् अवाप्ता असि बिच्युके चतुरान् पुनः लता कोमलदेहा त्वं भस्मरूच तनुस्तु अयं वार्ता वानरवक्त्रेण कथं युक्ता तव अनगे का प्रीतिः कुत्सिते पुंसि भविष्यति शुचिस्मिते वरः ते राजपुत्रः अस्तु मा कुरु त्वं वृथा हठं पिता ते दुःखमाप्नोति श्रुत्वा दात्री मुखात् वचः लग्नं बुबूलवृक्षेण कोमलतां मालतीलतां दृष्ट्वा कस्य मनः खेदं चतुरस्य न गच्छति दासरेखाय ताम्बूलदलानि कोमलानि कः ददाति भक्षणार्थाय मूर्खः अपि धरणीतले वीक्ष्य त्वां करसंलग्नां नारदाय समीपतः विवाहे वर्तमाने तु कस्य चेतः न दह्यति कुमुखेन समं वार्ता न रुचिं जनयति अतः आमृतेः तु कथं कालः शपितव्यः त्वया अमुना नारद उवाच इति मातुर्वचः श्रुत्वा दमयन्ति वृषातुरा मातरं प्राह तन्वङ्गी मयि सा कृतनिश्चया किं मुखेन च रूपेण मूर्खस्य च धनेन किं राज्येन अविदग्धस्य रसमार्ग अविदः अस्य च हरिण्यो अपि वने धन्याः या नादेन विमोहिताः मातः प्राणान् प्रयच्छन्ति धिङ् मूर्खान् मानुषान् भुवि नारदः वेति यां विद्यां मातः सप्तस्वरात्मिकां तृतीय कोऽपि न वेद शिवात् अन्यः पुमान् किल मूर्खेण सह संवासः मरणं तत्क्षणे क्षणे रूपवान् धनवान् त्याज्यः गुणहीनः नरः सदा धिङ् मैत्रीं मूर्खभूपाले तथा गर्वसमन्विते गुणज्ञे भिक्षुके श्रेष्ठा वचनात् सुखदायिनी स्वरज्ञः ग्रामवित्
कामं मूर्छना ज्ञान भेदभाक् दुर्लभः पुरुषश्च अष्टरसज्ञः दुर्बलो अपि वै यथा नयति कैलासं गंगा चैव सरस्वती तथा नयति कैलासं स्वरज्ञानविशारदः स्वरमानं तु यो वेद स देवः मानुषो अपि सन् सप्तभेदं न यो वेद स पशुः सुरराटपि मूर्छनाथान मार्गं तु श्रुत्वा मोदं न याति यः स पशुः सर्वथा ज्ञेयः हरिणाः पशवः न हि वरं विषधरः सर्पः श्रुत्वा नादं मनोहरम् अश्रोत्रे अपि मुदं याति दिक् सकर्णांश्च मानवान् बालो अपि सुस्वरं ज्ञेयं श्रुत्वा मुदितमानसः जायते किन्तु ते वृद्धाः न जानन्ति दिगस्तु तान् पिता मे किं न जानाति नारदस्य गुणान् बहून् द्वितीयः सामगः नास्ति त्रिषु लोकेषु तत्समः तस्मात् असौ मया नूनं मृतः पूर्वं समागमात् पश्चात् शापवशात् जातः वानर आस्यः गुण आकरः किन्नरा न प्रियाः कस्य भवन्ति तुरगाननाः गानविद्यासमायुक्ताः किं मुखेन वरेणः पितरं ब्रूहि मे मातः वृतो अयं मुनिसत्तमः तस्मात् त्वम् आग्रहं त्यक्त्वा देहि तस्मै च मामुदा नारद उवाच इति पुत्र्या वचः श्रुत्वा राज्ञे निवेदयत् आग्रहं सुन्दरी ज्ञात्वा सुतायाः नारदे मुनौ विवाहं कुरु राजेन्द्र दमयन्त्याः शुभे दिने मुनिना स च सर्वज्ञः वृतो असौ मनसा अनया नारद उवाच इति संज्योतितः राज्ञा संजयः पृथ्वीपतिः चकार विधिवत् सर्वं विधिं वैवाहिकं ततः एवं दारग्रहं कृत्वा वानरास्यः परन्तप स्थितः तत्रैव मनसा दह्यमानेन च अन्वहं यदा गच्छत् राजसुता सेवार्थं मम सन्निधौ अभवं दुःखसन्तप्तः तदा अहं वानर आननः दमयन्ती तु मां वीक्ष्य प्रफुल्लवदन अम्बुजा शोकं वानरवक्त्रत्वात् न चकार कदाचन एवं गच्छति काले तु सहसा पर्वतः मुनिः कुर्वन् तीर्थानि अनेकानि द्रष्टुं मां सम्भागतः मया अतिमानितः प्रेम्णा पूजितश्च यदा विधि आसीनः आसने दिव्ये वीक्ष्य मां दुःखितः हि अभूत् कृतदारं वानर आस्यं दीनं चिन्तातुरं वृषं दयावान् माम् उवाच इदं पर्वतः मातुलं कृशं मया नारदकोपात् त्वं शप्तो असि मुनिसत्तम निष्कृतिं तस्य शापस्य करोमि अद्य निशामय भव त्वं चारुवदनः मम पुण्येन नारद दृष्ट्वा राजसुतां चित्ते कृपा जाता मम अधुना नारद उवाच मयापि प्रवणं चित्तं कृत्वा श्रुत्वा अस्य भाषितम् अनुग्रहः कृतः सद्यः तस्य शापस्य तत्क्षणात् भागिनेय तवापि अस्तु गमनं सुरसद्मनि शापस्य अनुग्रहः कामन् कृतो अयं पर्वत अधुना नारद उवाच जातो अहं चारुवदनः वचनात् तस्य पश्यतः राजपुत्री तु सन्तुष्टा मातरं प्राह सत्वरं मातः ते सुमुखः जातः जामाता च महादितिः वचनात् पर्वतस्य अद्य मुक्तशापः मुनेः अभूत् तच्छ्रुत्वा वचनं राज्ञा कथितं तत्तु राजनी ययो द्रष्टुं मुनिं तत्र सञ्जयः प्रीतिमांस्तदा धनं समर्पितं राज्ञा सन्तुष्टेन तदा महत् मह्यं च भागिनेयाय पारिबर्हं महात्मना एतत्ते सर्वम् अज्ञातं वर्तनं यत् पुरातनं माययाः बलमाहात्म्यं हि अनुभूतं यथा मया संसारे अरिमत् महाभाग माया गुणकृते अनृते तनुभृत्तु सुखी नास्ति न भूतः न भविष्यति कामक्रोधो तथा लोभः मत्सरः ममता तथा अहङ्कारः मदः केन जिताः सर्वे महाबलाः सत्वं रजस्तमश्चैव गुणाः त्रय इमे किल कारणं प्राणिनां देहसम्भवे सर्वथा मुने कस्मिंश्चित् समये व्यास वने अहं विष्णुना सह गच्छन् हास्यविनोदेन स्त्रीभावं गमितः क्षणात् राजपत्नीत्वम् आपन्नः मायाबलविमोहितः पुत्रा प्रसूता बहवः गृहे तस्य नृपस्यः व्यास उवाच संशयो अयं महान् साधो श्रुत्वा ते वचनं किल कथं नारीत्वम् आपन्नः त्वं मुने ज्ञानवान् वृषं कथं च पुरुषः जातः ब्रूहि सर्वम् अशेषतः कथं पुत्राः त्वया जाताः कस्य राज्ञः गृहे अञ्जसा एतदाख्याहि चरितं मायायाः महदद्भुतं मोहितं च यया सर्वम् इदं स्थावरजङ्गमं न तृप्तिम् अधिगच्छामि शृण्वन् तव कथामृतं
ग्रन्थार्थतत्त्वं च सर्वसंशयनाशनम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां षष्ठस्कन्धे नारदस्य मायादमयन्त्या सह विवाहवर्णनं नाम सप्तविंशोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ अष्टाविंशोऽध्यायः। नारद उवाच निशामया मुनिश्रेष्ठ गदतो मम सत्कथां मायाबलं सुदुर्ज्ञेयं मुनिभिः योगवित्तमैः मायया मोहितं सर्वं जगत्स्थावरजङ्गमं ब्रह्मादिस्तम्भपर्यन्तम् अजया दुर्विभाव्यया कदाचित् सत्यलोकाद्वै श्वेतद्वीपे मनोहरे गतो अहं दर्शनकाङ्क्षी हरेः अद्भुतकर्मणः वादयन् महतीं वीणां स्वरतान विभूषितां गायत्रं गायमानस्तु साम सप्तस्वरान्वितं दृष्टः मया देवदेवः चक्रपाणिः गदाधरः कौस्तुभ उद्भासित उरस्कः मेघश्यामः चतुर्भुजः पीताम्बरपरिधानः मुकुट अङ्गदराजितः लक्ष्म्या सह विलासिन्या क्रीडमानः मुधायुतः वीक्ष्य मां कमलादेवी गता अन्तर्धानम् अन्तिकात् सर्वलक्षणसम्पन्ना सर्वभूषणभूषिता नारीणां प्रवराकान्ता रूपयौवनगर्विता सुप्रिया वासुदेवस्य वरचामीकरप्रभा अन्तर्गृहं गतां दृष्ट्वा सिन्धुजां व्यञ्जन अन्वितां मया पृष्टः देवदेवः वनमाली जगत्प्रभुः भगवन् देवदेवेश पद्मनाभ सुरारिहन् कथं च मां गता दृष्ट्वा दृष्ट्वा माम् आगच्छन्तम् अन्तिकात् न अहं विटः न वा धूर्तः तापसो अहं जगद्गुरो जितेन्द्रियः जितक्रोधः जितमायः जनार्दन। नारद उवाच निशम्य वचनं किञ्चित् गर्वयुक्तं जनार्दनः उवाच मां स्मितं कृत्वा वीणावत् मधुरां गिरं विष्णुरुवाच नारद एवं विधा नीतिः न स्थातव्यं कदाचन पतिं विना अन्य सान्निध्ये कस्यचित् योषया क्वचित् मायासु दुर्जया विद्वन् योगिभिः जितमारुतैः सांख्यविद्भिः निराहारैः तापसैश्च जितेन्द्रियैः देवैश्च मुनिशार्दूल यत्त्वया उक्तं वचो अधुना जितमायो अस्मि गीतज्ञ न एवं वाच्यं कदाचन न अहं शिवः न वा ब्रह्मा जेतुं तां प्रभवो अपि अजां मुनयः सनकाद्याः च कः त्वं के अन्ये क्षमा जये देवदेहं नृदेहं वा तिर्यग्देहम् अथापि वा बिभ्रियात् यः शरीरं च स कथं तां जयेत् अजां त्रियुतः तां कथं मायां जेतुं शक्तः पुमान् भवेत् वेदवित् योगवित् वापि सर्वज्ञः विजितेन्द्रियः कालो अपि तस्या रूपं हि रूपहीनः स्वरूपकृत् तद्वशे वर्तते देही विद्वान् मूर्ख अथ मध्यमः कालः करोति धर्मज्ञं कदाचित् विकलं पुनः स्वभावात् कर्मतः वापि दुर्ज्ञेयं तस्य चेष्टितं। नारद उवाच इत्युक्त्वा विरतः विष्णुः अहं विस्मयमानसः तम् अब्रवं जगन्नाथं वासुदेवं सनातनं रमापते कथं रूपा माया सा कीदृशी पुनः कियत् बला क्व संस्थाना कस्य आधारा वदस्व मे द्रष्टुकामो अस्मि तां मायां दर्शय आशु महीधर ज्ञातुमिच्छामि तां सम्यक् प्रसादं कुरु मापते। विष्णुरुवाच त्रिगुणा सा अखिल आधारा सर्वज्ञा सर्वसम्मता अजेया अनेकरूपा च सर्वं व्याप्य स्थिता जगत् दिदृक्षा यदि ते चित्ते नारद आरोहणं कुरु गरुडे मत्समेतः अद्य गच्छावः अन्यत्र साम्प्रतं दर्शयिष्यामि ते मायां दुर्जयाम् अजितात्मभिः दृष्ट्वा तां ब्रह्मपुत्र त्वं विषादे मां मनः कृताः इत्युक्त्वा देवदेवः मां सस्मार विनतासुतं स्मृतमात्रस्तु गरुडः तदा अगात् हरिसन्निधौ आगतं गरुडं वीक्ष्य आरुरोह जनार्दनः सम् आरोप्य च मां पृष्ठे गमनाय कृत आदरः चलितः विनतापुत्रः वैकुण्ठात् वायुवेगवान् प्रेरितः यत्र कृष्णेन गन्तुकामेन काननं महावनानि दिव्यानि सरांसि सरितः तथा पुरग्राम आकारादींश्च केट कर्वट गोव्रजान् मुनीनाम् आश्रमान् रम्यान् वापीश्च सुमनोहराः पल्वलानि विशालानि ह्रदान् पङ्कजभूषितान् मृगाणां च वराहाणां वृन्दानि
अपि अवलोक्य च गतौ आवां कन्या कुब्ज समीपं गरुडासनौ तत्र रम्यं सरः दिव्यं दृष्टं पङ्कजमण्डितं हंस कारण्डव आकीर्णं चक्रवाह उपशोभितं नानावर्णैः प्रफुल्लैश्च पङ्कजैः उपरञ्जितं शुचिमिष्टजलं भृङ्गयूतनाथ विराजितं मामाह भगवान् वीक्ष्य तडागं परम अद्भुतं स्पर्धकं च उदतेः क्षीरं मिष्टं वारि विशेषतः श्री भगवानुवाच पश्य नारद गम्भीरं सरः सारसनादितं सर्वत्र पङ्कजैः चन्नं स्वच्छनीर प्रपूरितम् अत्र स्नात्वा गमिष्यावः कन्याकुब्जं पुरोतमम् इत्युक्त्वा गरुडात् आशु माम् उत्थार्य व्यतारयत् विहस्य भगवान् तत्र जग्राह मम तर्जनीं स्तुवन् सरोवरं भूयः तीरे माम् अनयत् प्रभुः विश्रम्य तटभागे तु स्निग्धश्चाये मनोहरे मामुवाच मुने स्नानं कुरु त्वं विमले जले पश्चात् अहं करिष्यामि तडागे अस्मिन् सुपावने साधूनामिव चेतांसि जलानि निर्मलानि च सुरभीणी परागैस्तु पङ्कजानां विशेषतः इत्युक्तः अहं भगवता मुक्त्वा वीणां मृग अजिनं स्नानाय कृतदीहि तीरे गतः प्रेमसमन्वितः पादौ प्रक्षाल्य हस्तौ च शिखां बद्ध्वा कुशग्रहं कृत्वा आचम्य शुचिः तोये स्नातवान् अस्मि तज्जले यदा तस्मिन् जले रम्ये स्नातो अहं पश्यतः हरेः विहाय पौरुषं रूपं प्राप्तः स्त्रीत्वम् अनुत्तमं हरिः गृहीत्वा वीणा मे तथा कृष्णाजिनं शुभम् आरुह्य गरुडं तूर्णं जगाम स्वगृहं क्षणात् ततो अहं स्त्रीत्वम् आपन्नः चारुभूषणभूषितः तत्क्षणात् मनसः जाता पूर्वदेहस्य विस्मृतः असौ जगन्नाथः महती विस्मृता पुनः सम्प्राप्य मोहिनीरूपं तडागात् निर्गतो बहिः अपश्यं नलिनी जुष्टं सरः तद्विमलोदकं किम् एतत् इति मनसा अकरवं विस्मयं मुहुः एवं चिन्तयमानस्य नारीरूपधरस्य मे सहसा दृक्पथं प्राप्तः तत्र ताळध्वजः नृपः गज अश्वरथ वृन्दैश्च संवृतः रथसंस्थितः युवा भूषणसंवीतः देहवानिव मन्मथः वीक्ष्य मां भूपतिः तत्र दिव्यभूषणभूषिता राका चन्द्रमुखीं योषां विस्मयं परमं गतः पप्रच कासी कल्याणी कस्य पुत्री सुरस्य वा मानुषस्य च वा कान्ते गन्धर्वस्य उरगस्य च एकाकिनी कथं बाला रूपयवनभूषिता विवाहिता अथ कन्या वा सत्यं वद सुलोचने किं पश्यसि सुकेशान्ते तडागे अस्मिन् सुमध्यमे चिकीर्षितं पिक आलापे ब्रूहि मन्मथ मोहिनी भुङ्क्ष्व भोगान् मरालाक्षी मया सह कृशोदरी वाञ्छितान् मनसा नूनं कृत्वा मां पतिम् उत्तमम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां षष्ठस्कन्धे नारदेन स्त्रीत्वप्राप्तिवर्णनं नाम 28 सर्वं जगदम्बार्पणमस्तु। अथ 39 नारद उवाच इत्युक्तो अहं तदा तेन राज्ञा ताळध्वजेन च विमृश्य मनसा अत्यर्थं तम् उवाच विशाम्पते राजन् न अहं विजानामि पुत्री कस्य इति निश्चयं पितरौ क्व च मे केन स्थापिता च सरोवरे किं करोमि क्व गच्छामि कथं मे सुकृतं भवेत् निराधारा अस्मि राजेन्द्र चिन्तयामि चिकीर्षितं देवमेव परं राजन् न अस्ति अत्र पौरुषं मम धर्मज्ञो असि महीपाल यदा इच्छसि तथा कुरु तव अधीनाः अस्मि अहं भूप न मे को अपि अस्ति पालकः न पिता न च माता न स्थानं न च बान्धवाः इत्युक्तः असौ मया राजा बभूव मदनातुरः मां निरीक्ष्य विशालाक्षीं सेवकान् इति उवाचः नरयानम् आनयध्वं चतुर्वाह्यं मनोहरम् आरोहणार्थम् अस्याः तु कौशेय अम्बरवेष्टितं मृदु आस्तरण संयुक्तं मुक्ताजालविभूषितं चतुरस्रं विशालं च सुवर्णरचितं शुभम् तस्य तद्वचनं श्रुत्वा भृत्याः सत्वरगामिनः आनिन्युः शिबिकां दिव्यां मदर्थे वस्त्रवेष्टिताम् आरूढा अहं तदा तस्य प्रियचिकीर्षया मुदितः असौ गृहे नीत्वा मां तदा पृथ्वीपतिः विवाहविधिना राजा शुभे लग्ने शुभे दिने उपयेमे च मां तत्र हुतबुक् सन्निधौ ततः तस्य अहं वल्लभा जाता प्राणेभ्यः अपि गरीयसी सौभाग्यसुन्दरी इति एवं नाम तत्र कृतं मम रममाणः मया सार्धं सुखमाप महीपतिः नानाभोगविलासैश्च
विशेषश्च कामशास्त्र उदितैः तथा राजकार्याणि सन्त्यज्य क्रीडासक्तः दिवानिशं न असौ विवेद गच्छन्तं कालं कामकलारतः उद्यानेषु च रम्येषु वापीषु च गृहेषु च हर्म्येषु वरशैलेषु दीर्घिकासु वरासु च वारुणी मदमत्तः असौ विहरन् कानने शुभे विसृज्य सर्वकार्याणि मद अधीनः बभूवः व्यास अहं तेन संसक्ता क्रीडा रस वशीकृता स्मृतवान् पूर्वदेहं न पुंभावं मुनिजन्म च मम एवं पतिः योषा अहं पत्नीषु प्रिया सती पट्टराज्ञे विलासज्ञा स फलं जीवितं मम इति चिन्तयति तस्मिन् प्रेमबद्धा दिवानिशं क्रीडासक्ता सुखे लब्धा तं स्थिता वशवर्तिनी विस्मृतं ब्रह्मज्ञानं च शाश्वतं धर्मशास्त्रपरिज्ञानं तदा आसक्तमना स्थिता एवं विहरतः तत्र वर्षाणि 12 एव तु गतानि क्षणवत् कामक्रीडासक्तस्य मे मुने जाता गर्भवती च अहं मुदं प्राप नृपः तदा कारयामास विधिवत् गर्भसंस्कारकर्म च अपृच्छत् दोहदं राजा प्रीणयन् मां पुनः न अब्रवं लज्जामाना अहं नृपं प्रीतमनाभृशं सम्पूर्णे दशमे मासि पुत्रः जातः ततो मम शुभ्रे अह्नि ग्रह नक्षत्र लग्न ताराबल अन्विते बभूव नृपतेः गृहे पुत्रजन्म महोत्सवः राजा परमसन्तुष्टः बभूव सुतजन्मतः सूतक अन्ते सुतं वीक्ष्य राजा मुदमवापः अहं भूमिपतेः च आसं प्रिया भार्या परन्तप ततो वर्षद्वयान्ते वै पुनर्गर्भः मया वृद्धृतः द्वितीयः तु सुतः जातः सर्वलक्षणसंयुतः सुधन्वा इति सुतस्य अथ नाम चक्रे नृपः तदा वीरवर्मा इति ज्येष्ठस्य ब्राह्मणैः प्रेरितस्तु अयम् एवं 12 पुत्राश्च प्रसूता भूपसम्मताः मोहितः अहं तदा तेषां प्रीत्या पालनलालने पुनरष्टसुताः काले काले जाताः स्वरूपिणः गार्हस्थ्यं मे ततः पूर्णसम्पन्नं सुखसाधनं तेषां दारक्रियाः काले कृता राज्ञा यथा उचिताः स्नुषाभिः च तदा पुत्रैः परिवारः महानभूत् ततः पौत्रादिसम्भूताः ते अपि क्रीडारस अन्विताः आसन् नानारस उपेताः मोहवृद्धिकराः भृशं कदाचित् सुखम् ऐश्वर्यं कदाचित् दुःखम् अद्भुतं पुत्रेषु रोगजनितं देहसन्तापकारकं परस्परं कदाचित्तो विरोधो अभूत्सु दारुणः पुत्राणां वा वधूनां च तेन संतापसंभवः सुख दुःखात्मके घोरे मिथ्याचार करे भृशं संकल्पजनिते क्षुद्रे मग्नो अहं मुनिसत्तम विस्मृतं पूर्वविज्ञानं शास्त्रज्ञानं तथागतं योषभावे विलीनो अहं गृहकार्येषु सर्वथा अहंकारस्तु संजातः भृशं मोहविवर्धकः एते मे बलिनः पुत्राः स्नुषाः सुकुलसंभवाः एते पुत्राः सुसन्नद्धाः क्रीडन्ति मम वेषसु धन्या अहं खलु नारीणां संसारे अस्मिन् अहोभृशं नारदो अहं भगवता वञ्चितः मायया किल न कदाचित् मया अपि एवं चिन्तितं मनसा किल राजपत्नी शुभ आचारा बहुपुत्रा पतिव्रता धन्या अहं किल संसारे कृष्ण एवं मोहितस्तु अहम् अथ कश्चित् नृपः कामं दूरदेशाधिपः महान् अरातिभावमापन्नः पतिना सह मानद कृत्वा सैन्यसमायोगं रथैश्च वारणैः युतम् आजगाम कन्याकुब्जे पुरे युद्धम् अचिन्तयत् वेष्टितं नगरं तेन राज्ञा सैन्ययुतेन च मम पुत्राश्च पौत्राश्च निर्गताः नगरात् तदा संग्रामस्तुमुलः तत्र कृतः तैः तेन पुत्रकैः हतारणे सुताः सर्वे वैरिणा कालयोगतः राजा भग्नस्तु संग्रामात् आगतः स्वगृहं पुनः श्रुतं मया मृताः पुत्राः संग्रामे बृषदारुणे स हत्वा मे सुतान् पौत्रान् गतः राजा बलान्वितः क्रन्दमाना हि अहं तत्र गता समरमण्डले दृष्ट्वा तान् पतितान् पुत्रान् पौत्रांश्च दुःखपीडिता विललाप अहम् आयुष्मन् शोकसागर संप्लवे हा पुत्राः क्व गता मे अद्य हा हतास्मि दुरात्मना दैवेन अतिबलिष्ठेन दुर्वारेण अतिपापिना एतस्मिन् अन्तरे तत्र भगवान् मधुसूदनः कृत्वा रूपं द्विजस्य अगात् वृद्धः परमशोभनः सुवासा वेदवित् कामं मत्समीपं समागतः माम् उवाच अतिदीनां स क्रन्दमानां रणाजिरे
ब्राह्मण उवाच किं विषीदसि तन्वङ्गी भ्रमो अयं प्रकटीकृतः मोहेन कोकिल आलापे पति पुत्र गृहात्मके का त्वं कस्याः सुताः के अमी चिन्तय आत्मगतिं पराम् उत्तिष्ठ रोदनं त्यक्त्वा स्वस्था भव सुलोचने स्नानं च तिलदानं च पुत्राणां कुरु कामिनी परलोकगतानां च मर्यादा रक्षणाय वै कर्तव्यं सर्वथा तीर्थे स्नानं तु न गृहे क्वचित् मृतानां किल बन्धूनां धर्मशास्त्रविनिर्णयः नारद उवाच इत्युक्त्वा तेन विप्रेण वृद्धेन प्रतिबोधिता उत्थिता अहं नृपेण अत युक्ता बन्धुभिः आवृता अग्रतः द्विजरूपेण भगवान् भूतभावनः चलिता अहं ततः तूर्णं तीर्थं परमपावनं हरिः मां कृपया तत्र पुंतीर्थे सरसि प्रभुः नीत्वा आह भगवान् विष्णुः द्विजरूपी जनार्दनः स्नानं कुरु तडागे अस्मिन् पावने गजगामिनी त्यज शोकं क्रियाकालः पुत्राणां च निरर्थकम् कोटिशः ते मृताः पुत्राः जन्म जन्म समुद्भवाः पितरः पतयश्चैव भ्रातरः जामयः तथा केषां दुःखं त्वया कार्यं भ्रमे अस्मिन् मानस उद्भवे वितते स्वप्नसदृशे तापदे देहिनाम् इह नारद उवाच इति तस्य वचः श्रुत्वा तीर्थे पुरुषसंज्ञके प्रविष्टा स्नातु कामा अहं प्रेरिता तत्र विष्णुना मज्जनाति एव तीर्थेषु पुमान् जातः क्षणादपि हरिः वीणां करे कृत्वा स्थितः तीरे स्वदेहवान् उन्मज्य च मया तीरे दृष्टः कमललोचनः प्रत्यभिज्ञा तदा जाता मम चित्ते द्विजोत्तम संचिन्तितं मया तत्र नारदः अहम् इह आगतः हरिणा सह स्त्रीभावं प्राप्तः मया विमोहितः इति चिन्तापरश्च अहं यदा जातः तदा हरिः मामाह नारद आगच्छ किं करोषि जले स्थितः विस्मितो अहं तदा स्मृत्वा स्त्रीभावं दारुणं वृषं पुनः पुरुषभावश्च सम्पन्नः केन हेतुना इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां षष्ठस्कन्धे नारदस्य पुनः स्वरूपप्राप्तिवर्णनं नाम 39 सर्वं जगदम्बार्पणमस्तु। अथ 30 नारद उवाच मां दृष्ट्वा नारदं विप्रं विस्मितो असौ महीपतिः क्व गता मम भार्या सा कुतो अयं मुनिसत्तमः विललाप नृपः तत्र हा प्रिये इति मुहुर्मुहुः क्व गता मां परित्यज्य विलपन्तं वियोगिनं विना त्वां विपुलश्रोणी वृथा मे जीवितं गृहं राज्यं कमलपत्राक्षि किं करोमि शुचिस्मिते न प्राणा मे बहिः यान्ति विरहेण तव अधुना गतो वै प्रीतिधर्मस्तु त्वां ऋते प्राणधारणात् विलपामि विशालाक्षि देहि प्रत्युत्तरं प्रियं क्व गता सा मयि प्रीतिः या अभूत् प्रथमसङ्गमे निमग्ना किं जले सुब्रूः भक्षिता मत्स्यकच्छपैः गृहीता वरुणेन आशु मम दौर्भाग्ययोगतः धन्या सुचारु सर्वाङ्गी या त्वं पुत्रैः समागता अकृत्रिमस्तु पुत्रेषु स्नेहः ते अमृतभाषिणी न युक्तम् अधुना यन्मां विहाय त्रिदिवं गता विलपन्तं पतिं दीनं पुत्रस्नेहेन यन्त्रिता अभयं मे गतं कान्ते उभयं मे गतं कान्ते पुत्राः त्वं प्राणवल्लभा तथापि मरणं नास्ति दुःखितस्य भृशं प्रिये किं करोमि क्व गच्छामि रामः नास्ति महीतले रामाविरहजं दुःखं जानाति रघुनन्दनः विधिना निष्ठुरेण अत्र विपरीतं कृतं भुवि दम्पत्योः मरणं भिन्नं सर्वथा समचित्तयोः उपकारस्तो नारीणां मुनिभिः विहितः किल यदुक्तं धर्मशास्त्रेषु ज्वलनं पतिना सह एवं विलपमानं तं राजानं भगवान् हरिः निवारयामास तदा वचनैः युक्तियोजितैः श्री भगवान् उवाच किं विषीदसि राजेन्द्र क्व गता ते प्रियाङ्गना न श्रुतं किं त्वया शास्त्रं न कृतः असौ बुधाश्रयः का सा कः त्वं क्व संयोगः वियोगः कीदृशः तव प्रवाहरूपे संसारे नृणां नौ तरताम् इव गृहे गच्छ नृपश्रेष्ठ वृथा ते रुदितेन किं संयोगश्च वियोगश्च दैवाधीनः सदा नृणाम् अनया सह ते राजन् संयोगस्तु इह संवृतः भुक्ता त्वया विशालाक्षी सुन्दरी तनुमध्यमा न दृष्टौ पितरौ अस्याः त्वया प्राप्ता सरोवरे काकताली प्रसंगेन यद्भूतं तत्तथा गतम्
मा शोकं कुरु राजेन्द्र कालो हि दुरतिक्रमः कालयोगं समासाद्य भुङ्क्ष्व भोगान् गृहे यथा आगता गता सातु तथैव वरवर्णिने यथा पूर्वं तथा तत्र गच्छ कार्यं कुरु प्रभो रुदितेन तव अद्य एव न आगमिष्यति कामिनी वृथा शोचसि पृथ्वीश योगयुक्तः भव अधुना भोगः कालवशात् येति तथैव प्रतियाति च न अत्र शोकस्तु कर्तव्यः निष्फले भववर्त्मनि न एकत्र सुखसंयोगः दुःखयोगस्तु न एकतः घटिका यन्त्रवत् कामं भ्रमणं सुखदुःखयोः मनः कृत्वा स्थिरं भूप कुरु राज्यं यथा सुखम् अथवा न्यस्य दायादे वनं सेवया साम्प्रतं दुर्लभः मानुषः देहः प्राणिनां क्षणभङ्गुरः तस्मिन् प्राप्ते तु कर्तव्यं सर्वदा एव आत्मसाधनं जिह्वा उपस्थरसः राजन् पशुयोनिषु वर्तते ज्ञानं मानुषदेहे वै न अन्यासु च कुयोनिषु तस्माद् गच्छ गृहं त्यक्त्वा शोकं कान्तासमुद्भवं माया इयं भगवत्याः तु मया सम्मोहितं जगत् यया सम्मोहितं जगत् नारद उवाच इत्युक्तः हरिणा राजा प्रणम्य कमलापतिं कृत्वा स्नानविधिं सम्यक् जगाम निजमन्दिरं दत्त्वा राजं स्वपौत्राय प्राप्य निर्वेदमद्भुतं वनं जगाम भूपालः तत्त्वज्ञानम् अवाप च गते राजनि अहं वीक्ष्य भगवन्तम् अधोक्षजं तम् अब्रवं जगन्नाथं हसन्तं मां पुनः पुनः वञ्चितो अहं त्वया देव ज्ञातं मायाबलं महत् स्मरामि चरितं सर्वं स्त्रीदेहे यत्कृतं मया ब्रूहि मे देवदेवेश प्रविष्टो अहं सरोवरे विगतं पूर्वविज्ञानं स्नानात् एव कथं हरे योषिद्देहं समासाद्य मोहितो अहं जगद्गुरो पतिं प्राप्य नृपश्रेष्ठं पुलोमि वासवं यथा मनः तदेव तच्चित्तं देहः स च पुरातनः लिङ्गं तदेव देवेश स्मृतेः नाशः कथं हरे विस्मयो अयं महान् मे अत्र ज्ञाननाशं प्रति प्रभो कथया अद्य रमाकान्त कारणं परमं च यत् नारी देहं मया प्राप्य भुक्ता भोगाः अनेकशः सुरापानं कृतं नित्यं विधिहीनं च भोजनं मया तदेव न ज्ञातं नारदो अहम् इति स्फुटं जानामि अद्य यथा सर्वं विविक्तं न तदा विष्णुरुवाच पश्य नारद मायावी विलासो अयं महामते देहेषु सर्वजन्तूनां दशा भेदा हि अनेकशः जाग्रस्वप्न सुषुप्तिश्च स्तुर्या देहिनां दशा तथा देहान्तरे प्राप्ते सन्देहः कीदृशः पुनः सुप्तः नरः न जानाति न शृणोति वदति अपि पुनः प्रबुद्धः जानाति सर्वं ज्ञातम् अशेषतः निद्रया चाल्यते चित्तं भवन्ति स्वप्नसम्भवाः नानाविधा मनोभेदाः मनोभावाः हि अनेकशः गजः मां हन्तुम् आयाति न शक्तो अस्मि पलायने किं करोमि न मे स्थानं यत्र गच्छामि सत्वरः मृतं पितामहं स्वप्ने पश्यति गृह आगतं संयोगः तेन वार्ता च भोजनं सः मन्यते प्रबुद्धः खलु जानाति स्वप्ने दृष्टं सुखासुखं स्मृत्वा सर्वं जनेभ्यस्तु विस्तरात् प्रवदति अपि स्वप्ने कोऽपि न जानाति ब्रह्मो अयमिति निश्चयः तथा एव विभवः मायायाः दुर्गमः किल न अहं नारद जानामि पारं परमदुर्घटं गुणानां किल मायायाः नैव शम्भुः न पद्मजः को अन्यः ज्ञातुं समर्थः अभूत् मानतः मन्ददीः पुनः मायागुणपरिज्ञानं न कस्यापि भवेतिह गुणत्रयकृतं सर्वं जगत्स्थावरजङ्गमं विना गुणैः न संसारः वर्तते किञ्चिदपि अधः अहं सत्त्वप्रधानो अस्मि रजस्तमस्समन्वितः न कदाचित् त्रिभिः हीनः भवामि भुवनेश्वरः तथा ब्रह्मा पिता ते अत्र रजो मुख्यः प्रकीर्तितः तमः सत्त्वसमायुक्तः न ताभ्याम् उज्जितः किल शिवः तथा तमो मुख्यः रजस्तत्त्वं समावृतः गुणत्रयविहीनः तु नैव कोऽपि मया श्रुतः तस्मात् मोहो न कर्तव्यः संसारे अस्मिन् मुनीश्वर माया विनिर्मिते असारे अपारे परमदुर्घटे द्रष्टा माया त्वया अद्य एव भुक्ता भोगा हि अनेकशः किं पृच्छसि महाभाग तस्याः चरितमद्भुतम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां षष्ठस्कन्धे माया प्राबल्यवर्णनं नाम 30ोऽध्यायः सर्वं जगदम्बार्पणमस्तु। अथ 31ोऽध्यायः व्यासो उवाच निशामय महाराज ब्रवीमि विशद अक्षरं माहात्म्यं खलु मायायाः नारदात्तो मया श्रुतं मया पुनर्मुनिः पृष्टः नारदः सर्ववित्तमः श्रुत्वा कथां मुनेः तस्य नारीदेहसमुद्भवां ब्रूहि नारद पश्चात् किं कथितं हरिणा तदा
क्वागतश्च जगन्नाथः भवता सह माधवः नारद उवाच इत्युक्त्वा भगवान् तस्मिन् तडागे अतिमनोहरे आरुह्य गरुडं गन्तुं वैकुण्ठे च मनोददे मामुवाच रमाकान्तः यथा इष्टं गच्छ नारद ये हि वा मम लोकं त्वं यथा रुचि तथा कुरु ब्रह्मलोकं गतश्च अहम् आपृच्य मधुसूदनं भगवानपि देवेशः तत्क्षणात् गरुडासनः वैकुण्ठम् अगमत्तूर्णं माम् आदिश्य यथा सुखं ततो अहं पितृसदनं गतः याते जनार्दने चिन्तयन् सकलं दुःखं सुखं च परम अद्भुतं गत्वा प्रणम्य पितरं स्थितः यावत् पुरः पितुः तावत् पृष्ठः मुने पित्रा वीक्ष्य चिन्तातुरं तु माम् ब्रह्मोवाच क्वा गतोऽसि महाभाग कस्मात् चिन्तातुरः सुत स्वस्थं नैव अद्य पश्यामि मनस्ते मुनिसत्तम केनापि वञ्चितो असि त्वं दृष्टं वा किञ्चित् अद्भुतं विषण्णं गतविज्ञानं पश्यामि त्वां कथं सुत नारद उवाच इति पृष्टः तदा पित्रा भृस्यां सम् उपवेश्य च तम् अब्रुवं स्ववृत्तान्तं मायाबलसमुद्भवं वञ्चितो अहं पितः कामं विष्णुना प्रभविष्णुना स्त्रीभावं गमितः कामं वर्षाणि सुबहूनि अपि अनुभूतं महद्दुःखं पुत्रशोकसमुद्भवं प्रबोधितो अहं तेन एव मृदुवाक्य अमृतेन च पुनः सरोवरे स्नात्वा जातो अहं नारदः पुमान् किम् एतत् कारणं ब्रह्मन् यन्मोहम् अगमं तदा विस्मृतं पूर्वविज्ञानं तन्मयः तरसा कृतः एतत् मायाबलं ब्रह्म न जाने अहं दुरत्ययं ज्ञानहानिकरं जातं मूलं मोहस्य विस्फुटम् अनुभूतं मया सम्यक् ज्ञातं सर्वं शुभाशुभं कथं त्वं जितवान् तात तम् उपायं वदस्व मे नारद उवाच विज्ञप्तो असौ मया दाता प्रीतिपूर्वम् अतः परं मामुवाच स्मितं कृत्वा पिता मे वासवीसुत ब्रह्मोवाच दुर्जया एषा सुरैः सर्वैः मुनिभिश्च महात्मभिः तापसैः ज्ञानयुक्तैश्च योगिभिः पवन अशनैः न अहं तां सर्वथा ज्ञातुं शक्तः माया महाबलां विष्णुः ज्ञातुं न शक्तः च तथा शम्भुः उमापतिः दुर्ज्ञेया सा महामाया सृष्टिस्थिति अंतकारिणी कालकर्म स्वभावाद्यैः निमित्तकारणैः वृथा शोकं मा कुरु मेधाविन् तत्र माया महाबले न चैव विस्मयः कार्यः वयं सर्वे विमोहिताः नारद उवाच पित्रा इति उक्तः तदा व्यास ताम् आपृच्य गतस्मयः आगतो अस्मि अत्र पश्यन् वै तीर्थानि च वराणि च तस्मात् त्वमपि सन्त्यज्य मोहं कौरवनाशजं कालक्षयं सुखासीनः स्थाने अस्मिन् कुरु सत्तम अवश्यमेव भोक्तव्यं कृतं कर्म शुभाशुभं निश्चयं हृदये कृत्वा विचरस्व यथा सुखं व्यासोवाच इत्युक्त्वा नारदः राजन् गतः मां प्रतिबोध्य च अहं तच्चिन्तयन् वाक्यं यदुक्तं मुनिना तदा स्थितः सरस्वती तीरे कल्पे सारस्वते वरे काल अतिवाहनाय एतत् कृतं भागवतं मया पुराणम् उत्तमं भूप सर्वसंशयनाशनं नानाख्यानसमायुक्तं वेद प्रामाण्यसंश्रितं सन्देहो अत्र न कर्तव्यः सर्वथा नृपसत्तम यथा इन्द्रजालिकः कश्चित् पाञ्चालीं दारवीं करे कृत्वा नर्तयते कामं स्वेच्छया वशवर्तिनीं तथा नर्तयते माया जगत्स्थावरजङ्गमं ब्रह्मादिस्तम्भपर्यन्तं स देवासुरमानुषं पञ्चेन्द्रियसमायुक्तं मनश्चित्त अनुवर्तनं गुणाहातो कारणं राजन् सर्वेषां सर्वथा त्रयः कार्यं कारणसंयुक्तं भवति इति विनिश्चयः भिन्न भिन्न स्वभावाः ते गुणाः मायासमुद्भवाः शान्तः घोरः तथा मूढः त्रयस्तु विविधा यतः तत्समेतः पुमान् नित्यं तद्विहीनः कथं भवेत् न भवति एव संसारे रहितः तन्तुभिः पटः तथा गुणैः त्रिभिः हीनः न देही इति विनिश्चयः देवदेहः मनुष्यः वा तिरश्चः वा नराधिप गुणैः विरहितः न स्यात् मृत्विहीनः घटो यथा ब्रह्मा विष्णुः तथा रुद्रः त्रयः च अमी गुणाश्रयाः कदाचित् प्रीतियुक्ताः ते तथा अप्रीतियुताः पुनः तथा विषादयुक्ताः ते भवन्ति गुणयोगतः ब्रह्मा कदाचित् सत्वस्थः तदा शान्तः समाधिमान् प्रीतियुक्तः भवेत् सर्वभूतेषु ज्ञानसंयुतः पुनः सत्त्वविहीनस्तु रजोगुणसमावृतः तदा भवेत् घोररूपः सर्वत्र अप्रीतिसंयुतः यदा तमोगुण आविष्टः बाहुल्येन भवेत् विधिः
तदा विषादसम्पन्नः मूढः भवति न अन्यथा माधवो अपि सदा सत्त्वसंश्रितः सर्वथा भवेत् यदा शान्तः प्रीतियुक्तः भवेत् ज्ञानसमन्वितः स एव रज आधिक्यात् अप्रीतिसंयुतः भवेत् घोरश्च सर्वभूतेषु गुण अधीनः रमापतिः रुद्रः अपि सत्त्वसंयुक्तः प्रीतिमान् शान्तिमान् भवेत् रज उन्मीलितः सो अपि घोरः प्रीतिविवर्जितः तमोगुणयुतः सो अपि मूढः विषादयुक् भवेत् एते यदि गुण अधीनाः ब्रह्म विष्णु हर आदयः सूर्यवंश उद्भवाः तद्वत् सोमवंशभवाः अपि मनु आदयश्च ये प्रोक्ताः 14 युगे युगे अन्येषां चैव का वार्ता संसारे अस्मिन् नृपोत्तम माया अधीनं जगत्सर्वं स देवासुरमानुषं तस्माद् राजन् न कर्तव्यः सन्देहो अत्र कदाचन देही माया परिधानः श्रेष्ठते तद्वशानुगः सा च माया परे तत्त्वे संविद्रूपे अपि सर्वदा तद् अधीना प्रेरिता च तेन जीवेषु सर्वदा ततो माया विशिष्टां तां संविदं परमेश्वरीं मायेश्वरीं भगवतीं सच्चिदानन्दरूपिणी ध्यायेत् तथा आराधयेत् च प्रणमेत् च जपेतपि तेन सा दया भूत्वा मोचयति एव देहिनं स्वमायां संहरति एव स्वानुभूति प्रधानतः भुवनं खलु माया स्यात् ईश्वरी तस्य नायिका भुवनेशी ततः प्रोक्ता देवी त्रैलोक्यसुन्दरी तद्रूपे यदि सक्तं स्यात् चित्तं भूमिपते सदा मायया किं भवेत् तत्र सदसद्भूतया नृप तस्मात् माया निरासार्थं न अन्यद्वै देवतान्तरं समर्थं तो विना देवीं सच्चिदानन्दरूपिणीं तमो राशिं नाशयितुं शक्तं नैव तमः भवेत् किन्तु भानुप्रभा चन्द्रविद्युत् वह्निप्रभा आदयः तस्मात् मायेश्वरीम् अम्बां स्वप्रकाशां तु संविदम् आराधयेत् अतिप्रीत्या मायागुणनिवृत्तये इति सम्यक् मया आज्ञातं वृत्रासुरवधादिकं यत्पृष्टं राजशार्दूल किम् अन्यत् श्रोतुमिच्छसि पूर्वार्धो अयं पुराणस्य कथितः तव सुव्रत यत्र देव्याः तु महिमा विस्तरेण उपपादितः एतद् रहस्यं श्रीमातुः न देयं यस्य कस्यचित् देयं भक्ताय शान्ताय देवी भक्तिरताय च शिष्याय ज्येष्ठपुत्राय गुरुभक्तियुताय च इदम् इदम् अखिलकथानां सारभूतं पुराणं निखिलनिगमतुल्यं सप्रमाण अनुविद्धं पठति परमभावात् यः शृणोति इह भक्त्या स भवति धनवान् वै ज्ञानवान् मानवः अत्र इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां षष्ठस्कन्धे भगवतीमाहात्म्यवर्णनं नाम 31 सर्वं जगदम्बार्पणमस्तु षष्ठस्कन्धः समाप्तः।